नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। परमादरणीयान् विदुषः आचार्यान् प्रणम्य भूषणसारस्य सुवर्थप्रकरणस्य पाठः आरभ्यते। अद्य चतुर्थ्यर्थविचारः वर्तते। ह्यः पञ्चम्यर्थविचारः एवञ्च अवधेः भेदाः अस्माभिः अवगतः। अद्य चतुर्थ्यर्थविचारः वर्तते। कारिकायां येन क्रमेण विभक्त्यर्थः निर्दिष्टः वर्तते तेनैव क्रमेण कौण्डभट्टेन अत्र सुवर्थप्रकरणे विभक्त्यर्थः विचारितो वर्तते। तस्मात् सिद्धान्तकौमुद्याः भूषणसारग्रन्थे व्यत्याससत्त्वेपि दोषः न भवति। सिद्धान्तकौमुद्यां तु प्रथमा, तदनन्तरं द्वितीया, तदनन्तरं तृतीया, तदनन्तरं चतुर्थी, ततः पंचमी इति एवं क्रमः वर्तते खलु। अत्र प्रथमं द्वितीया, तदनन्तरं तृतीया, ततः सप्तमी, तदनन्तरं पंचमी, तदनन्तरं चतुर्थी, एवं खलु। षष्ठी विभक्तेः अर्थविचारः ईषदेव अग्रे वर्तते। प्रसंगसंगत्या षष्ठ्यर्थः विचारितः वर्तते। षष्ठ्यर्थे महान् विचारः न कृतः। इदानीं क्रमप्राप्तः विभक्त्यर्थः चतुर्थ्यर्थः वर्तते। चतुर्थी विभक्तेः अर्थः उद्देश्यम्। उद्देश्यं चतुर्थ्यर्थः। पूर्ववत् अत्रापि प्रश्नः स्यात् यत् संप्रदाने चतुर्थी विभक्तिः विधीयते खलु, तर्हि संप्रदानं चतुर्थ्यर्थः भवेत्, न तु उद्देश्यं चतुर्थ्यर्थः। यदि उद्देश्ये चतुर्थी एतादृशं भगवतः पाणिनेः सूत्रं स्यात् तदा उद्देश्यं चतुर्थ्यर्थः वक्तुं शक्येत। किन्तु तादृशं सूत्रं तु नास्ति। सूत्रं तु वर्तते संप्रदाने चतुर्थी। तर्हि संप्रदाने अर्थे चतुर्थ्याः विहितत्वात् संप्रदानं चतुर्थ्यर्थस्य न तु उद्देश्यं चतुर्थ्यर्थः। तर्हि उद्देश्यस्य चतुर्थ्यर्थत्वं कथं लभ्यते इत्याकांक्षायां संप्रदान संज्ञा विधायकं सूत्रं कौण्डभट्टः व्याख्याति। सम्यक् चतुर्थ्यर्थः संप्रदाने अर्थे चतुर्थी भवति, तथापि चतुर्थ्यर्थः न संप्रदानम् अपितु उद्देश्यमेव चतुर्थ्यर्थः भवति। कुतः इति चेत् संप्रदानं नाम किं? तर्हि संप्रदान संज्ञा विधायकं सूत्रं वर्तते कर्मण यमभिप्रैति ससंप्रदानम्। पंचपदात्मकम् इदं सूत्रं
कर्मणा इति तृतीयान्तं पदम, यम इति द्वितीयान्तं पदम, अभिप्रैति इति तिङन्तं पदम, स इति प्रथमान्तं पदम, संप्रदानम इति प्रथमान्तं पदम। अत्र तत्संप्रदानम इति वक्तव्यमासीत्, किन्तु उद्देश्य विधेययोः ऐक्यम् आपादयत् सर्वनां तत्तल्लिङ्गभाग् भवति इति कृत्वा विधेयगत लिङ्गस्य तच्छब्दे सत्वात् विधेयगत लिङ्गस्य तच्छब्दे अभावात् अपितु उद्देश्यगत लिङ्गस्यैव विप्रादि उद्देश्यगत लिङ्गस्यैव तच्छब्दे सत्वात् अत्र सः इति निर्देशः वर्तते, अन्यथा तत्संप्रदानम् इति स्यात्। कर्मणा यम अभिप्रैति, अभिप्रैति इत्युक्ते कर्ता, अभिप्रैति इत्यत्र ति प्रत्ययः वर्तते कर्तरि, अतः कर्ता कर्मणा यम अभिप्रैति, यम अभिप्रैति संबद्धुम इच्छति तत्संप्रदानम। तर्हि कर्मत्वं किं धात्वर्थ निरूपितम् अत्र ग्राह्यम्। कर्मणा कर्ता कर्मणा यम अभिप्रैति संबद्धुम इच्छति तादृश इच्छा विषयीभूतस्य संप्रदान संज्ञा भवति खलु। अत्र कर्मत्वं किं क्रिया निरूपितं, तर्हि प्रत्यासत्या दान क्रिया निरूपितं कर्मत्वं ग्राह्यं वर्तते। अतएव प्राचीनैः दानस्य कर्मणा यम अभिप्रैति तत्संप्रदानम् इति सूत्रस्य अर्थं वर्णयन्ति। एवञ्च दाधात्वर्थ निरूपितं यत् कर्मत्वं तद्विशिष्टेन यम अभिसंबद्धुम इच्छति कर्ता तस्य संप्रदान संज्ञा। तर्हि यत् तदोर नित्य संबंधः येन यम संबद्धुम इच्छति इत्यत्र यत् शब्देन यस्य ग्रहणं ससंप्रदानम् इत्यत्र तच्छब्देनापि तस्यैव ग्रहणम्। विप्रायगां ददाति इत्यत्र देवदत्तः दानस्य कर्मणा, दानस्य कर्म वर्तते गौः, तया गवा दानस्य कर्मणा यम विप्रं संबद्धुम इच्छति तस्य विप्रस्य संप्रदान संज्ञा भवति। एवं खलु। तर्हि अत्र संप्रदानत्वं किम आयातम, दान क्रिया निरूपित कर्मणा इच्छा इच्छियोद्देश्यत्वं यत्र भवति तदेव संप्रदानं भवति। दानस्य कर्मणा यम संबद्धुम इच्छति तत्संप्रदानम्। तर्हि अत्र संबंधः दान क्रिया कर्म द्वारकः संबंधः वर्तते। तेन संबंधेन इच्छियोद्देश्यत्वं यत्र भवति तस्य संप्रदान संज्ञा भवति। तर्हि इच्छियोद्देश्यस्य संप्रदान संज्ञा वर्तते। अतः संप्रदानत्वं नाम उद्देश्यत्वम्। उद्देश्यत्वस्यैव संप्रदानत्वे उद्देश्यं चतुर्थ्यर्थः भवति। उद्देश्यस्य चतुर्थ्यर्थत्वेव दण्डप्रहरणाधिकरणस्यापि संगतिः भवति। कुतः? इदानीम् उद्देश्यत्वम् इत्युक्ते शेषत्वम्, शेषः इत्युक्ते अंगम, शेषी इत्युक्ते अंगी।
अंगी इत्युक्ते प्रधानम, शेषः इत्युक्ते अप्रधानम। तर्हि मीमांसा शास्त्रे द्वे कर्माणि स्तः, प्रतिपत्तिकर्म अर्थकर्म। प्रतिपत्तिकर्म अर्थकर्म। प्रतिपत्तिकर्म इत्युक्ते यस्य कर्मणः अनुष्ठानाभावे यागजन्य फले वैगुण्यं भवति, तत्कर्म प्रतिपत्तिकर्म। दर्श पूर्णमासाभ्याम स्वर्ग कामो यजेत इत्यादि स्थले दर्श यागे पौर्णमास यागे च इत्युक्ते अमावस्यायां पूर्णिमायां च त्रयः यागाः विधातव्याः। यागात् पूर्वं केचन प्रयाजाः अपि विहिताः वर्तन्ते। एवञ्च यागानन्तरम् अनुयाजाः अपि विहिताः वर्तन्ते। प्रयाज ज्ञायते खलु? प्रयाजः अनुयाजः याज्यभागः। प्रयाजः इत्युक्ते इत्युक्ते अहं वदामि। प्रयाजः इत्युक्ते यागः क्रियते खलु, याग संपादनार्थं ये विधयः यागात् पूर्वम् अपेक्षन्ते ते सर्वेपि प्रयाजाः भवन्ति। यथा इष्टिका निर्माणं, वेदिका निर्माणं, काष्ठपेटिकायाः निर्माणं, व्रीहेर अवहननम् इत्यादि सर्वं यागात् पूर्वमेव भवति खलु। अत्र यदि यागः करणीयः तर्हि भूमेः चयनं करणीयं न वा, इष्टिकायाः चयनं करणीयं न वा, करणीयं भवति खलु। यूपस्य चयनं करणीयं न वा, कस्य वृक्षस्य यूपः स्यात् इति चयनं एतत् सर्वं करणीयं भवति न वा। तर्हि यागात् पूर्वं करणीयं भवति पश्चात् वा? पूर्वं। तर्हि यागात् पूर्वं ये विधयः अनुष्ठीयन्ते ते सर्वेपि प्रयाजाः भवन्ति। तेषां संख्या 5 वर्तते, 5 प्रयाजाः। एवं खलु। अनुयाजः इत्युक्ते अनोः पश्चात्, अनुः इत्युक्ते पश्चात्। कस्मात् पश्चात्? यागस्य पश्चात्। ये विधयः वर्तन्ते ते अनुयाजाः इति कथ्यन्ते। यागस्य समाप्तिः जाता खलु। याग समाप्ति अनन्तरं केचन विधयः वर्तन्ते। इदानीम् इदं पात्रं कुत्र स्थापनीयम्, इदं पात्रं इदं दानं कस्मै देयम् इत्यादि सर्वं निर्धारितमस्ति। अतः यागस्य समाप्त्यनन्तरं यानि कर्माणि अनुष्ठीयन्ते तानि सर्वाणि अनुयाजपद वाच्यानि भवन्ति। याज्यभागः, याज्यभागः इत्युक्ते यागस्य मध्ये केचन विधयः विहिताः वर्तन्ते। यथा यागे प्रायः अध्वर्युः, उद्गाता, होता, ब्रह्मा, एते 4 ऋत्विजः भवन्ति खलु। तर्हि याज्यभागः इत्युक्ते यदा हविः प्रदानानन्तरम् अवशिष्ट हवेः भागः निर्धारितः वर्तते। अवशिष्ट याज्य कियत् याज्य भागं कः ग्रहीष्यति इत्यपि निर्धारितमस्ति। तर्हि तद्ग्रहण विधिः याज्य भाग इति कथ्यते इति सामान्यतः ज्ञानार्थम्। अवगतवान्? तर्हि याज्ञे प्रयाजे अनुयाजे याज्य भागे वा यज्ञ मध्ये वा
कानिचित् कर्माणि प्रतिपत्ति कर्माणि वर्तन्ते, कानिचित् कर्माणि अर्थकर्माणि वर्तन्ते। प्रधान विधिम् उद्दिश्य यत् कर्म विहितं वर्तते तत् कर्म प्रतिपत्ति कर्म भवति, एवञ्च अंगम उद्दिश्य यत् कर्म विहितं वर्तते तत् कर्म अर्थकर्म भवति। अर्थात शेषम उद्दिश्य यत् कर्म विहितं वर्तते तत् कर्म अर्थकर्म भवति। यथा अमावस्यायां पूर्णिमायां च त्रयः यागाः करणीयाः। दर्शपूर्णमास यागे षड् यागाः भवन्ति खलु। अमावस्यायां त्रयः यागाः, पूर्णिमायां च त्रयः यागाः। तर्हि अमावस्यायां विहिताः त्रयः यागाः कस्य यागस्य अंगं वर्तते? दर्शपूर्णिमा। तर्हि प्रधानस्य दर्शपूर्णमास यागस्य इमानि कर्माणि विहितानि वर्तन्ते। अतः अमावस्यायाम् अनुष्ठितं कर्म प्रतिपत्ति कर्म वर्तते, एवं खलु। किन्तु तस्मिन्नेव कर्मणि कर्तारं यजमानम् उद्दिश्य प्रासनादि विहितं वर्तते। प्रासनं कर्तव्यं खलु यजमानेन। एवमेव यदा यजमानः गात्रविमानं करोति, यज्ञ काले गात्रविमानं करोति, तदा तस्य कृते जञ्जभ्यमानः इति अस्य धात्वर्थ प्रकरणे भवद्भिः अधीतं स्यात्। इति प्रायश्चित्त कर्म करणीयं भवति। अथवा यदि अपशब्दानां प्रयोगं करोति तथा सति सह यजमानः सारस्वतेष्टिं पुर्या इति पस्पसायाम् अस्ति खलु। इति इमानि यत् यानि कर्माणि वर्तन्ते तानि कर्माणि शेषं यजमानम् उद्दिश्य विहितानि वर्तन्ते। अतः इदं कर्म किं वर्तते? अर्थकर्म, एवं खलु। अत्र संप्रदानस्य शेषत्वादेव सोमयागे क्रीते सोमे मैत्रावरुणाय दण्डं प्रयच्छति इति वाक्यं श्रूयते। अत्र सोमयागः प्रधानं कर्म वर्तते। प्रधानकर्मणः शेषः वर्तते मैत्रावरुणः। एवञ्च शेषं मैत्रावरुणम् उद्दिश्य दण्डदानं विहितमस्ति। दण्डदानं मैत्रावरुणं शेषम् उद्दिश्य दण्डदानं विहितं वर्तते। सोमे क्रीते मैत्रावरुणाय दण्डं प्रयच्छति। दण्डः ज्ञायते खलु? लट्, यष्टिः। तर्हि सोमे क्रीते मैत्रावरुणाय दण्डं प्रयच्छति। तर्हि मैत्रावरुणम् उद्दिश्य दण्डदानं विहितं वर्तते खलु। तर्हि मैत्रावरुणः शेषः वर्तते, शेषी वा? शेषः वर्तते। अतः शेषम् उद्दिश्य दण्डदानस्य विहितत्वात् दण्डदानं न प्रतिपत्ति कर्म अपितु अर्थकर्म वर्तते इति दण्डप्रहरणाधिकरणे मीमांसकैः निर्णयः कृतः। यदि संप्रदानम् अथ च शेषं भिन्नं भिन्नं स्यात् तर्हि दण्डदानस्य अर्थकर्मत्व व्यवस्था भंगा स्यात्। यतोहि दण्डदानं प्रतिपत्ति कर्म न वर्तते अपितु अर्थकर्म वर्तते। तर्हि इदानीम् अर्थकर्मत्वं दण्डदानस्य कदा संभवति? यदा शेषम् उद्दिश्य तस्य विधानं स्यात् तदा एव। इदानीं संप्रदानं भिन्नं, शेषपदार्थश्च भिन्नः। तदा मैत्रावरुणम् उद्दिश्य
दंडदानस्य विधानेपि मैत्रावरुणः यदि शेषः न स्यात् तर्हि दंडदानस्य अर्थकर्मत्वं न स्यात् एवं खलु। अतः यह शेष पदार्थः मीमांसा शास्त्रे यह वर्तते तदेव अस्माकं वैयाकरणानां संप्रदानम् अस्ति एवं खलु। एकवारं पठन्तु। उद्देश्यः चतुर्थ्यर्थः तथा हि संप्रदाने चतुर्थी तच्च कर्मणा यमभिप्रति ससंप्रदानम् इति सूत्रात् कर्मणा करणभूतेन यम अभिप्रैति ईप्सति तत्कारकं संप्रदानम् इत्यर्थकात् उद्देश्यम्। चतुर्थ्यर्थः इत्यर्थकात् उद्देश्यम चतुर्थ्यर्थः। उद्देश्यम कह करके रुको मत, इत्यर्थकात् उद्देश्यम। हाँ, ईप्सति तत्कारकं संप्रदानम् इत्यर्थकात् उद्देश्यम्। चतुर्थ्यर्थः उद्देश्यं चतुर्थ्यर्थः इदमेव शेषित्वम्। तदुद्देश्यक इच्छा विषयत्वञ्च शेषत्वम् इत्येव पूर्वतन्त्रे निरूपितम्। पूर्वतन्त्रे इत्युक्ते मीमांसा तन्त्रे। अतएव प्रासनवन् मैत्रावरुणाय अतएव प्रासनवत् यथा प्रासनम् अर्थकर्म वर्तते न प्रतिपत्ति कर्म तदवत् दंड प्रहरणाधिकरणे दंडदानस्यापि अर्थकर्मत्वं यन्निरूपितं तत् संगच्छते। अतएव प्रासनवत् मैत्रावरुणाय दंड प्रदानम् इत्यधिकरणे क्रीते सोमे मैत्रावरुणाय दंडं प्रयच्छति इति विहितं दंडदानं न प्रतिपत्तिः किन्तु चतुर्थी श्रुत्या अर्थकर्मेति तत्र निर्णीतम्। न प्रतिपत्ति कर्म अपितु चतुर्थी श्रुत्या वाक्ये सोमे क्रीते मैत्रावरुणाय दंडं प्रयच्छति। अत्र मैत्रावरुणाय इति चतुर्थी श्रुतिः वर्तते खलु। तर्हि चतुर्थी श्रुत्या मैत्रावरुण इत्यस्य शेषत्वं वर्तते खलु, संप्रदानत्वं वर्तते। तर्हि इदानीं संप्रदानम् उद्दिश्य दंडदानं विहितं वर्तते। अतः दंडदानस्य प्रधान कर्म अंगत्वाभावेन प्रतिपत्ति कर्मत्वं न वर्तते अपितु अर्थकर्मत्वम् एव। यथा प्रासनस्य प्रासनं कर्तारम् उद्दिश्य विहितं खलु। प्रासनं कर्तारम् उद्दिश्य विहितं। तर्हि प्रासनं प्रधान विधि संस्कारकः न भवति। प्रधान विधि संस्कारकं प्रासनं न भवति। न ज्ञातम्। न प्रासनं प्रधान विधि संस्कारकं न भवति। इदानीं प्रधानं किं भवति? यज्ञः। तर्हि प्रासनं कं संस्करोति? कर्तारं संस्करोति, प्रधानं विधिं न संस्करोति एवं खलु। तर्हि प्रासनं संस्कारार्थमेव विहितं वर्तते खलु। तर्हि प्रासनेन कस्य संस्कारः जायते? कर्तुः संस्कारः जायते। तस्मात् प्रासनं यथा अर्थकर्म वर्तते तदवत् दंडदानेन कस्य संस्कारः स्यात्? मैत्रावरुणस्य संस्कारः स्यात्। इदानीं प्रधानः यः सोमयागः वर्तते तस्य उपकारः न भवति। अनेन कस्य उपकारः संस्कारः भवति? मैत्रावरुणस्य संस्कारः भवति। प्रधानीभूतस्य सोमयागस्य अनेन न संस्कारः एवं खलु। अतः दंडदानम् अर्थकर्म वर्तते, प्रतिपत्ति कर्म नास्ति। न अवगतम्? हाँ, चल अद्य समापयन्तु। रजकाय वस्त्रं ददाति इत्यपि इदानीम् अत्र मतभेदः वर्तते। रजकाय वस्त्रं ददाति अयं प्रयोगः भाष्यकारस्य इष्टः। भाष्यकार मते रजकाय वस्त्रं ददाति अयमेव प्रयोगः। वार्तिककार मते रजकस्य वस्त्रं ददाति अयमेव प्रयोगः साधु। रजकाय वस्त्रं ददाति अयं प्रयोगः साधु न वर्तते। कुतः? वार्तिककार मते
सम्यक् प्रदीयते अस्मै इति संप्रदानम्। संप्रदानम् इति अनवर्थ संज्ञा वर्तते। तर्हि दानम् इत्युक्ते स्वत्वनिवृत्तिपूर्वक पर स्वत्वोत्पत्ति ही दानम। स्वत्वनिवृत्तिपूर्वक स्वत्वनिवृत्तिपूर्वक पर सत्वोत्पत्ति ही यत्र भवति तद् दानम् इति कथ्यते। तत्र यदि अधिकं शैत्यं बाधते चेत् अग्रे एवं खलु। तर्हि रजकाय दानम् इत्युक्ते तस्य फलितार्थ कथनं किं? यत् अपुनर्ग्रहणाय दीयते तदेव दानं भवति। रजक यदि रजकः आगच्छति एवं खलु, रजकम् उद्दिश्य यदि वस्त्रं दद्मः तर्हि केवलं वस्त्रस्य क्षालनं भवतु इति धिया एव रजकम् उद्दिश्य वस्त्रस्य प्रदानं वर्तते। इदानीम् अपुनर्ग्रहणाय वस्त्रं न दीयते, रजकम् उद्दिश्य दीयते वा? अतः तादृशस्थले वस्तुतः दानं नास्ति। तस्मात् संप्रदानत्वस्य रजके अभावात् तस्मात् चतुर्थी न भवति, अपितु संबंध विवक्षायां षष्ठी भवति। अतः रजकस्य वस्त्रं ददाति अयमेव प्रयोगः वार्तिककाराणां मते साधु वर्तते। भगवान् भाष्यकारः वदति यत् संप्रदानम् इति अनवर्थ संज्ञा न वर्तते। कुतः इति चेत् कर्मणा यमभिप्रैति ससंप्रदान, कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्रे क्रियाग्रहणं कर्तव्यम्। क्रियया यमभिप्रैति तदपि संप्रदानम् पत्येसेते एवम् अस्ति खलु। अस्य वार्तिकस्य प्रत्याख्यानाय भगवता भाष्यकृता कर्मत्वञ्चेह यत्किंचित् धात्वर्थ निरूपितं ग्राह्यं न तु धात्वर्थ निरूपितं एव कर्मत्वं ग्राह्यं। तथा च अकर्मक स्थलेपि शयन निरूपित शयन क्रिया अस्ति खलु। कर्मणा यमभिप्रैति ससंप्रदानं कर्मपदेन कर्मसंज्ञकमेव न ग्राह्यम्, कर्मसंज्ञकमेव न ग्राह्यम्, अपितु कर्म शब्देन कृत्रिमम् अकृत्रिमं च उभयविधं कर्म ग्राह्यम्। कृत्रिमं कर्म भवति कर्तुरीप्सिततमं कर्म इति सूत्रेण विहितं कर्म। तद् यदि गृह्यते चेत् विप्राय गां ददाति इत्यादौ कर्तुरीप्सिततमं कर्म इति सूत्रेण विहितेन गो पदार्थेन सह विप्रेण साकं संबंधः ईप्स्यमानः वर्तते। तस्मात् विप्रस्यापि संप्रदान संज्ञा भवति। पत्येषेति इत्यत्र अकृत्रिमं यत् कर्म वर्तते क्रियारूपं शयन क्रियारूपं तत्कर्म किम् उद्दिश्य वर्तते? पतिम् उद्दिश्य वर्तते। अतः तादृशस्थलेपि पत्युः संप्रदान संज्ञा भवति। तस्मात् पत्येसेते इत्यत्रापि संप्रदान संज्ञा पति पदार्थस्य संप्रदान संज्ञायां सत्यां चतुर्थी संप्रदानेति सूत्रेणैव चतुर्थी भविष्यति। अत्र संप्रदान संज्ञा विधानार्थं क्रियाग्रहणं कर्तव्यं। क्रियया यमभिप्रैति सोऽपि संप्रदानम् इति वार्तिकं नारम्भणीयम् इति भाष्यकारस्य आशयः। एवं खलु। तर्हि भाष्यकार मते दानस्य कर्मणा यम अभिप्रैति तदेव संप्रदानं भवति इति अर्थः न विवक्षितः। अन्यथा वार्तिकस्य प्रत्याख्यानम् असंगतं स्यात्। पत्येसेते इत्यत्र दानस्य कर्मणा पत्या साकं संबंधः न विवक्षितः वर्तते। तस्मात्
पत्युः संप्रदान संज्ञा न स्यात् तदर्थं वार्तिकम् आरम्भणीयम् किन्तु भाष्यकारैस्तु वार्तिकं प्रत्याख्यातं वर्तते तस्मात् भाष्यकार मते संप्रदानम् इत्यत्र अनवर्थ संज्ञा नास्ति अतः यथा खंडिकोपाध्यायः शिष्याय चपेटां ददाति इत्यत्र संप्रदानत्वं वर्तते शिष्य पदार्थस्य तदवत् तत्रापि स्वत्व निवृत्ति पूर्वक पर सत्वोत्पत्तिः नास्ति खलु खंडिकोपाध्यायः शिष्याय चपेटां ददाति उपाध्यायः रुष्टः आसीत् शिष्यः आगतः उपाध्यायः महान् आतप कालः आसीत् खलु आतपात् उपाध्यायः आगतः शिष्यः न पठति स्म एसी मध्ये उपविश्य एवं निद्राति स्म तदा कोपः आगतः खंडिकोपाध्यायस्य अतः पकड़ करके 2-3 जमा दिया तर्हि खंडिकोपाध्याय शिष्याय चपेटां ददाति अत्र शिष्य पदार्थस्य संप्रदानत्वं वार्तिकाराणामपि अभिप्रेतं वर्तते भाष्यकाराणामपि अभिप्रेतं वर्तते तर्हि वार्तिकार नयेपि अत्र स्वसत्वोत्पत्ति पूर्वक परसत्वोत्पत्ति रूपं दानं नास्ति खलु तथापि शिष्य पदार्थस्य संप्रदान संज्ञा स्वीक्रियते न वा स्वीक्रियते तदवत् रजकाय वस्त्रं ददाति इत्यत्रापि संप्रदानत्वं भवितुमर्हति तर्हि भाष्यकार मते खंडिकोपाध्याय शिष्याय चपेटां ददाति इतिवत् रजकाय वस्त्रं ददाति अयमपि प्रयोगः साधुरेव अवगतम् पठन्तु भवति खलु अतएव इदानीं रजकस्य वस्त्रं ददाति अयमेव प्रयोगः साधु रजकाय वस्त्रं ददाति इति प्रयोगः न साधु इति वक्तुं न शक्यते खलु भाष्यकार मते वार्तिकारेणापि खंडिकोपाध्याय शिष्याय चपेटां ददाति इति प्रयोगः वार्तिकारैरपि स्वीक्रियते एव अन्यथा वार्तिकार मते किं स्यात् खंडिकोपाध्याय शिष्यस्य चपेटां ददाति यथा रजकस्य वस्त्रं ददाति दृष्टान्तः सर्वदा उभयवादि सिद्धः भवति अत्र रजकाय वस्त्रं ददाति इति प्रयोगः वर्तते खलु अयं प्रयोगः साधु तत्र दृष्टान्तः वदति भूषणकारः खंडिकोपाध्याय शिष्याय चपेटां ददाति इतिवत् तर्हि खंडिकोपाध्यायः शिष्याय चपेटां ददाति इत्यत्र यथा शिष्यस्य संप्रदानत्वम् उभयवादि सिद्धं वर्तते दृष्टान्तः सर्वदा उभयवादि सिद्धः वक्तव्यो भवति न वा मिथ्यात्वानुमानेपि शुक्तिरूप्ये मिथ्यात्वं तु द्वैताद्वैतोभयवादि सिद्धं वर्तते खलु अतः उभयवादि सिद्धं दृष्टान्तमादाय स्वपक्षस्य उपस्थापनम् यदि उभयवादि सिद्धः दृष्टान्तः न स्यात् तर्हि सः दृष्टान्तः एव न स्यात् दृष्टान्तः भवेत् न भवेत् तर्हि खंडिकोपाध्याय शिष्याय चपेटां ददाति अयं प्रयोगः वार्तिकारैरपि स्वीकरणीयः वार्तिकाराणां मतेपि शिष्यस्य संप्रदानत्वम् अस्ति एवञ्च भाष्यकाराणां मतेपि शिष्यस्य संप्रदानत्वं वर्तते इति कृत्वा खंडिकोपाध्यायः शिष्याय चपेटां ददाति अयं प्रयोगः उभयवादिभ्यां साधु स्वीक्रियते एवं खलु इदानीं तद्दृष्टान्तीकृत्य रजकाय वस्त्रं ददाति अस्य प्रयोगस्य साधुत्वं वक्तुं शक्यते यतोहि तत्रापि इत्युक्ते खंडिकोपाध्यायः शिष्याय चपेटां ददाति इत्यत्र स्वत्वनिवृत्तिपूर्वक पर स्वत्वोत्पत्ति रूपं दानं नास्ति तथापि संप्रदानत्वं भवति न वा कथं भवति अत्र कर्मणा इत्युक्ते धात्वर्थ क्रिया निरूपितं यत् कर्म
तेन कर्मणा, तेन करणभूतेन कर्मणा यम संबद्धुम इच्छति तस्य संप्रदान संज्ञा भवति। ददाति इत्यत्र दानं तादृशम एव दानं स्वसत्व निवृत्ति पूर्वक परसत्वोत्पत्ति रूपम दानम एव विवक्षितम इति न, अपितु दाधात्वर्थ क्रिया विवक्षिता वर्तते। तर्हि इदानीं भाष्यकाराणां मते कर्मणा इत्यस्य अर्थः क्रियया, क्रिया च कृत्रिमं कर्म अपि भवति, अकृत्रिमं कर्म अपि क्रिया शब्देन ग्रहीतुं शक्यते। तर्हि इदानीं क्रियया इत्युक्ते कृत्रिम कर्म रूप क्रियया शिष्येन साकं खण्डिकोपाध्यायः संबद्धुम इच्छति न वा? इच्छति। अतः इच्छियोद्देश्यस्य शिष्यस्य संप्रदान संज्ञा भविष्यति। तथा च खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इत्यत्र यथा संप्रदान संज्ञा भवति शिष्यस्य, तद्वत् रजकाय वस्त्रं ददाति इत्यत्रापि धात्वर्थ क्रिया वर्तते। दानं तादृशं नास्ति, किन्तु धातु वर्तते, अतः कश्चन अर्थः वक्तव्यः खलु, दानानुकूलो व्यापारः। तर्हि दानानुकूल व्यापार निरूपितं, दान निरूपितं कर्मत्वं वस्त्रे अस्ति न वा? अस्ति। अतः कृत्रिम कर्म रूप क्रियया रजकेन साकं देवदत्तः संबद्धुम इच्छति, अतः इच्छियोद्देश्यस्य रजकस्य संप्रदान संज्ञा भविष्यति। तथा च देवदत्तः रजकाय वस्त्रं ददाति, अयमपि प्रयोगः साधुरेव। भाष्यकार अवगतम्? रजकाय वस्त्रं ददाति इत्यपि खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इति भाष्योदाहरणात् इष्टमेव। वृत्तिकारास्तु सम्यक् प्रदीयते यस्मै तत् संप्रदानम् इत्यन्वर्थ संज्ञया स्वस्वत्व निवृत्ति पर्यन्तम् अर्थं वर्णयन्तः रजकस्य वस्त्रम् इत्येव आहुः। इदञ्च अनिराकरणात् कर्तुस्त्यागाङ्गं इदं संप्रदानं त्रिविधं भवति। अनिराकरणात् एवं खलु? अग्रे कर्तुस्त्यागाङ्गं कर्मण्येप्सितम् प्रेरणानुमतिभ्याञ्च लभते संप्रदानम्। प्रेरणानुमतिभ्याञ्च लभते संप्रदानताम्। लभते संप्रदानताम्। तर्हि संप्रदानं त्रिविधम्। अनिराकर्तृ संप्रदानम्, अनुमन्त्रि संप्रदानम्, एवञ्च प्रेरकं संप्रदानम्। यथा यत्र न प्रार्थयते न वा निराकरोति तादृश स्थले यत् संप्रदानं वर्तते तत् अनिराकर्तृ संप्रदानम्। यथा सूर्याय अर्घ्यं ददाति, सूर्यः न प्रार्थयते यत् मह्यम् अर्घ्यं देहि इति न प्रार्थयते। यदा कश्चन ददाति तदा न निराकरोति, न वा वदति यत् त्वया दीयमानम् अर्घ्यम् अहं स्वीकरोमि इति न वदति। वदति वा? न वदति। अतः न प्रार्थयते, न अनुमन्यते, न निराकरोति। तस्मात् सूर्याय अर्घ्यं ददाति इत्यत्र सूर्यः अनिराकर्तृ संप्रदानं वर्तते। द्वितीयमस्ति प्रेरकम्। विप्राय काम ददाति इत्यत्र विप्र प्रेरकं संप्रदानं वर्तते। सः विप्रः भृशं प्रेरयति राजानं, मह्यं गां देहि, गोदानेन स्वर्ग प्राप्तिः भवति, एवमेवम् अर्थवादं कृत्वा प्रेरयति, त्वया गोदानं कर्तव्यम्। तथा च इदानीं सः प्रेरितः सन् स राजा विप्राय गां ददाति। तर्हि अत्र विप्रः राजानं प्रेरयति, तथा राजा विप्राय गां ददाति। तर्हि अत्र प्रेरकं संप्रदानं वर्तते विप्रः, एवं खलु? तृतीयम् अनुमन्त्री इत्युक्ते केवलम् अनुमन्यते। अनुमन्यते इत्युक्ते स्वीकरोति, न प्रेरयति, प्रेरयति न वा
निराकरोति किंतु स्वीकरोति। यथा उपाध्याय गाम ददाति, उपाध्याय यदा किंचित दीयते तदा उपाध्यायः न प्रेरयति, भो छात्र मह्यं लेखनीं ददातु इति न प्रेरयति। यदा कश्चन छात्रः आगत्य गुरुजी लेखनी ले लीजिए, तदा सः न निराकरोति अपितु अनुमन्यते यत् अस्तु स्वीकरोमि। तर्हि उपाध्याय गां ददाति इत्यत्र उपाध्याय यत् संप्रदानं वर्तते तत् अनिराकर्तृ नहीं क्या अनुमंत्री संप्रदानं वर्तते इत्युक्ते न प्रेरयति न वा निराकरोति अपितु दीयमानं गोदानं स स्वीकरोति एवं खलु। अतः इदं तृतीयं संप्रदानं वर्तते। इदञ्च अनिराकरणात् कर्तुस्त्यागाङ्गं कर्मणेप्सितं प्रेरणानुमतिभ्याञ्च लभते संप्रदानताम् इति वाक्यपदीया त्रिविधं सूर्याय अर्घ्यं ददाति इति आद्यं। नात्र सूर्यः प्रार्थयते न अनुमन्यते न निराकरोति। प्रेरकं विप्राय गां ददाति, अनुमन्त्री उपाध्यायाय गां ददाति। अत्र सर्वत्र प्रकृति प्रत्ययार्थयोः अभेदः संसर्गः। यदा शक्तिमत् कारकं वर्तते तदा द्वितीया विभक्तेः आश्रयः अर्थः, तथा सति ग्रामं गच्छति इत्यत्र द्वितीयार्थ आश्रयेन सह प्रकृत्यर्थस्य अभेद संबंधेन अन्वयः। तर्हि ग्रामाभिन्न आश्रय कर्मकं गमनम् इति बोधः एवं खलु। तर्हि शक्तिमत् कारकम् इति पक्षे सर्वत्रापि प्रत्ययार्थेन साकं प्रकृत्यर्थस्य अभेद संबंधेन अन्वयः भवति। अत्र सर्वत्र प्रकृति प्रत्ययार्थयोः अभेदः संसर्गः। अत्र सर्वत्र इत्युक्ते अत्र पक्षे शक्तिमत् कारकम् इति पक्षे सर्वत्र सर्वविभक्त्यर्थ स्थले प्रकृत्यर्थस्य प्रत्ययार्थेन साकं अभेद संबंधेन अन्वयः। विभक्तीनां धर्मीवाचकत्वात्। उतः अभेद संबंधेन अन्वयः विभक्तीनां धर्मीवाचकत्वात्। धर्मीवाचकम् इत्युक्ते धर्मः वर्तते आश्रयत्वं, धर्मी आश्रयः, धर्मः अवधित्वं, धर्मी अवधिः एवं खलु। तर्हि विभक्तीनां धर्मीवाचकत्वं वर्तते। इदं कुतः उच्यते? यतो हि नैयायिकैः विभक्तीनां धर्मवाचकत्वम् अङ्गीकृतं वर्तते। तेषान्नये द्वितीया विभक्तेः अर्थः कर्मत्वम्, अयं धर्मः वर्तते। द्वितीया विभक्तेः अर्थः कर्मत्वम्, अयं धर्मः वर्तते। तृतीया विभक्तेः अर्थः कर्तृत्वम्, तृतीया विभक्तेः अर्थः कर्तृत्वञ्च कृतिरूपं भवति। तर्हि नैयायिकानान्नये व्यापारान्वयी कृतिः तृतीया विभक्तेः अर्थः भवति एवं खलु। तर्हि येषान्नये कर्मत्वं द्वितीया विभक्तेः अर्थः वर्तते, तेषान्नये कर्मणि द्वितीया इत्यत्र कर्मपदस्य कर्मत्वम् अर्थः। कर्मपदस्य धर्मबोधकत्वं तैः अंगीक्रियते, धर्मीबोधकत्वं न अंगीक्रियते। अस्माभिः शक्तिमत्कारकम् इति पक्षे कर्मणि द्वितीया, कर्तृकरणयोस्तृतीया, संप्रदाने चतुर्थी, अपादाने पंचमी, अधिकरणे सप्तमी इत्यादि सर्वस्थलेषु कर्म करण कर्तृ संप्रदानापादानाधिकरण अधिकरणादीनां धर्मीवाचकत्वमेव स्वीक्रियते, धर्मवाचकत्वं न स्वीक्रियते। धर्मीवाचकत्वे च प्रकृत्यर्थस्य प्रत्ययार्थेन साकम् अभेद संबंधेन अन्वयः भवति। एवञ्च प्रकृत्यर्थस्य प्रत्ययार्थेन साकम् अभेद संबंधेन अन्वयः इत्यत्र हेतुः वर्तते धर्मीवाचकत्वात्, विभक्तीनां धर्मीवाचकत्वात् एवं खलु। विभक्तीनां धर्मीवाचकत्वात्
धर्ममात्र वाचकत्वे कर्मणि द्वितीया इति सूत्र स्वरसभंगा धर्म मात्र वाचकत्वे यदि धर्म मात्र वाचकत्वम अंगीक्रियेत तथा सति कर्मणि द्वितीया इत्यत्र सूत्र स्वारस्य भंगः भवति। कुतः इत्युक्ते कर्मत्वे द्वितीया कर्तृत्व कर्तृकरणत्वयोस्तृतीया संप्रदानत्वे चतुर्थी अपादानत्वे पंचमी अधिकरणत्वे सप्तमी इति एवं सूत्रम निर्मातव्यमासीत् भगवता पाणिनिना खलु, किंतु भगवता पाणिनिना तथा सूत्रम न निर्दिष्टं वर्तते अपितु कर्मणि द्वितीया इति सूत्रम निर्दिष्टम् अस्ति। अतः अत्र कर्मपदं न धर्मबोधकम् अपितु धर्मीबोधकम् एव वर्तते। कर्मपदस्य धर्मबोधकत्वे एव द्वितीयार्थः कर्मत्वरूप धर्मः इति वक्तुं शक्यते, किन्तु कर्मपदं यदा धर्मबोधकं नास्ति धर्मीबोधकं वर्तते तर्हि द्वितीया विभक्तेः धर्मे शक्तिग्राहकं कर्मणि द्वितीया इति सूत्रं न भवितुमर्हति अपितु धर्मिणी एव शक्तिग्राहकं भवति। एवं खलु, तर्हि धर्मी वर्तते आश्रयः, अतः आश्रय एव द्वितीया विभक्त्यर्थः। एवं धर्ममात्र वाचकत्वे कर्मणि द्वितीया इति सूत्र स्वरसभंगापत्तेः कर्मार्थक कृत्यधितादौ तथा अदर्शनाच्च। अत्र येषां नये कर्मादिपदानां धर्मबोधकत्वं वर्तते तैः उच्यते यत् भगवतः पाणिनेः उभयथापि सूत्रे निर्देशः वर्तते द्व्येकयोर्द्विवचनैकवचने। अत्र द्व्येकशब्दौ धर्मपरौ स्तः, तर्हि तत्र यथा द्विशब्दस्य द्वित्वम् एकशब्दस्य एकत्वम् अर्थः क्रियते न वा? बहुषु बहुवचने अत्र बहुशब्दस्य बहुत्वम्, तर्हि यथा द्वयेक बहुशब्दानां धर्म बोधकत्वं भवद्भिः अंगीक्रियते तद्वत् कर्मणि द्वितीया इति स्थलेपि धर्मबोधकत्वं स्वीक्रियताम्। तत्र धर्मबोधकत्वे सूत्रस्वारस्य भंगः न भवति, अत्र धर्मबोधकत्वे कथं सूत्रस्वारस्य भंगः स्यात्? तत्र न भवति, सूत्रस्वारस्य भंगः न भवति। तत्रापि तु इदं वक्तुं शक्यते खलु द्व्येकयोर्द्विवचनैकवचन इत्यत्र द्व्येक शब्दयोः यदि द्वित्वम् एकत्वं च अर्थः स्यात् तर्हि द्वित्वैकत्वयोः द्विवचनैकवचने बहुत्वे बहुवचनम् एवं सूत्रं निर्मातव्यमासीत् खलु, किन्तु एवं सूत्रं तु तत्र न निर्मितम्। अतः द्व्येकयोर्द्विवचनैकवचने इति सूत्रे द्व्येकशब्दयोः धर्मवाचकत्वेपि सूत्रस्वारस्य भंगः न भवति। तद्वत् कर्मणि द्वितीया इत्यत्र कर्मपदस्यापि धर्मवाचकत्वे सूत्रस्वारस्य भंगः न भवेत् इत्यरुचेराः कर्मार्थक कृत्तद्धितादौ तथा दर्शनात् इत्युक्ते यदा कर्मणि कृत्संज्ञकः प्रत्ययः उच्यते तथा सति कर्मणि विहितः कृत्संज्ञकः प्रत्ययः धर्मिणम् एव बोधयति, धर्मं न बोधयति। कुतः? पक्वः तण्डुलः इत्यत्र पक्वपदार्थ तण्डुल पदार्थयोः अभेद संबंधेन शाब्दबोधः सर्वानुभव सिद्धः। यदि कृत्संज्ञकः अक्त प्रत्ययः यदि कर्मत्व रूपम अर्थम बोधयेत् तदा प्रकृति अर्थस्य कर्मत्वे अभेद संबंधेन अन्वयः न संभवति। तथा च इदानीं तण्डुल पदार्थेन साकमपि अभेद संबंधेन अन्वयः न स्यात्। पक्व इत्यस्य अर्थः कीदृशः स्यात्? पक्व यदि अक्त प्रत्ययार्थ कर्मत्वं स्यात् तर्हि तण्डुलः पक्वः इत्यस्मात् वाक्यात् कीदृशः अर्थबोधः स्यात्?
तण्डुलाभिन्न आश्रय वृत्ति कर्मत्वम्। तण्डुलः पक्वः अस्ति खलु, तर्हि तण्डुल वृत्ति कर्मत्वम् अथवा तण्डुलाभिन्न आश्रय वृत्ति कर्मत्वम् अयमर्थः स्यात्। किन्तु अभेद तण्डुलाभिन्न पक्वाभिन्न तण्डुलः तण्डुलाभिन्न विक्लित्याश्रयो वा इति अभेद संबंधेन अन्वयः भवति। एतत् अभेद संबंधेन अनुभव सिद्ध शाब्द बोधोपपत्त्यर्थं कृत प्रत्ययेन धर्मिणः एव बोधः भवति इति स्वीकार्यम्। तत्रापि तयोरेव कृत्यक्त खलर्था इति सूत्रे भावकर्मणोः इत्यस्य अधिकारः वर्तते। तर्हि तत्र यथा कर्मपदं धर्मिणमेव बोधयति न तु धर्मं बोधयति, अतः कृत संज्ञकः प्रत्ययः धर्मणी अर्थे एव जायन्ते, कृत संज्ञकाः प्रत्ययाः धर्मण्यर्थे एव जायन्ते न तु धर्मे अर्थे। अतएव पक्वः तण्डुलः पक्ता देवदत्तः इत्यादि अभेद संसर्गक शाब्दबोधः भवति। तद्वत् कर्मणि द्वितीया इति सूत्रेपि कर्मपदं धर्मिणमेव बोधयति न तु धर्मम्। अवगतम्? तद्धिते शतेन क्रीतः सत्यः। अत्र शतेन क्रीतः सत्यः, तर्हि शत शब्दात् करणे अर्थे विहितः खलु यत् प्रत्ययः, तर्हि इदानीम् अश्वाभिन्न शतकरणकम् अयमेव बोधः भवति खलु। यदि तत्रापि करणत्व शक्तेः बोधः स्यात् तर्हि शतेन क्रीतः अश्वः सत्यः अश्वः सत्यः अश्वः इति समानाधिकरण्येन प्रयोगः न स्यात्। समानाधिकरण्येन कुत्र प्रयोगः? यत्र अभेद संबंधेन अन्वयः भवति तदा। इदानीं करणार्थे यदि तद्धित प्रत्ययः विहितः तदा तु सामानाधिकरण्येन प्रयोगः वक्तुं शक्यते। यदा धर्मे अर्थे करणत्व धर्मे अर्थे तद्धित प्रत्ययः विहितः स्यात् तदा सामानाधिकरण्येन अन्वयः वक्तुं न शक्यते। तथा च सत्यः अश्वः इति इत्यपि प्रयोगः न स्यात्। कर्मार्थक कृत्तधितादौ तथा दर्शनाच्च द्वितीयाद्यर्थक बहुव्रीहौ प्राप्तोदकः। एवमेव इदानीं प्राप्तोदकः अत्र द्वितीयार्थक बहुव्रीहि वर्तते। अनेकमन्य पदार्थे इति सूत्रे शेषे बहुव्रीहौ इत्यस्य अधिकारः भवति खलु। शेष पदार्थः कः? यस्य त्रिकस्य विशिष्य समासः नोक्तः सः शेषः। तर्हि सुऔजस् इति प्रत्ययान्तस्यैव विशिष्य समासस्तुक्तः वर्तते विशेष्येन बहुलं, किन्तु विशिष्य यथा द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः तृतीया तत्कृतार्थेन गुणवचनेन चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः पंचमी भयेन षष्ठी शेषे सप्तमी शौण्डैः इत्यादि सूत्रैः द्वितीयादीन् उद्दिश्य विशिष्य समासो विहितः वर्तते। तदवत् प्रथमाम् उद्दिश्य विशिष्य समासः न विहितः। एवं खलु। अतः शेषे बहुव्रीहि। शेष इत्युक्ते प्रातिपदिकार्थातिरिक्ते कर्मण्यादौ अर्थे बहुव्रीहि समासः भवति। तेन द्वितीया बहुव्रीहि, तृतीया बहुव्रीहि, चतुर्थी बहुव्रीहि, पंचमी षष्ठी सप्तमी बहुव्रीहि भवति। एवं खलु। एवञ्च शेषपदाधिकारादेव कर्माद्यर्थे बहुव्रीहि समानाधिकरणानाञ्च बहुव्रीहि इति लभ्यते। अत्र प्राप्तम् उदकं यम् अत्र द्वितीयार्थे बहुव्रीहि समासः वर्तते। तथा च प्राप्तम् उदकम् अस्मात् वाक्यात् कीदृशः बोधः भवति? किं प्राप्तम् उदकं यम्
इति तु प्राप्तोदकः इत्यस्मात् भवति। उदककर्तृक प्राप्तिकर्मी भूतः ग्रामः इति प्राप्तोदकात् भवति। प्राप्तम् इत्युक्ते प्राप्तिकर्तृभिन्नम् उदकम् भवति खलु। प्राप्तम् इत्यनेन प्राप्तिकर्तृभिन्नम् उदकम् इति बोधः भवति खलु। तर्हि प्राप्तोदकः इत्यस्मात् वाक्यात् यः समासार्थः कर्म वर्तते तेन साकं प्राप्तोदक पदार्थस्य अभेद संबंधेन अन्वयः भवति। अन्य पदार्थः कः वर्तते? ग्रामः। तर्हि प्राप्तो अत्र वृत्ति विग्रहयोः विशेष विशेषण भावे व्यत्यासः वर्तते। बहुव्रीहि समासे स व्यत्यासः स्वीक्रियते। तर्हि अत्र प्राप्तोदकः इत्यनेन उदककर्तृक प्राप्ति कर्म इति अर्थः बोध्यते। समासार्थः वर्तते उदककर्तृक प्राप्ति कर्म, अन्य पदार्थः वर्तते ग्रामः। तर्हि उदककर्तृक प्राप्ति कर्म इत्यस्य ग्राम पदार्थेन साकम् अभेदान्वयः भवति। यदि अत्रापि कर्मार्थे अर्थात द्वितीयार्थे बहुव्रीहि समासः विहितः वर्तते। द्वितीयार्थ यदि कर्मत्वं स्यात् तथा सति अभेदान्वयः न स्यात्, किन्तु अभेदान्वयः भवति। तर्हि समासेनापि धर्मिवाचकत्वलाभात् द्वितीया विभक्तेः अपि धर्मिवाचकत्वमेव स्वीकर्तव्यम्, धर्मवाचकत्वं न स्वीकर्तव्यम्। भवतां पुस्तके समासेन धर्मिवाचकत्व अलाभात् इति पाठः अस्ति किम्? लाभात् स एव पाठः युक्तः। मम पुस्तके अलाभात् इति आसीत्। केषाञ्चित् पुस्तके धर्मिवाचकत्वालाभात् इति पाठः वर्तते। अलाभात् अस्ति, लाभात् वा अस्ति? तर्हि खण्ड तत्र दण्डः न अपेक्षते। धर्मिवाचकत्व अलाभात् इत्यत्र यदि दण्डः निष्कास्यते चेत् धर्मिवाचकत्वलाभः एवं खलु। अतः धर्मिवाचकत्व शब्दानन्तरं दण्डः न अपेक्षते। सुपां कर्मादयोप्यर्थाः संख्या च तथा च अत्र अन्यदपि प्रमाणं वर्तते। सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङाम्। सुपां कर्मादयः अपि अर्थाः। तर्हि यदि सुपां कर्मादयोप्यर्था यदि द्वितीया विभक्तेः कर्मत्वम् अर्थः स्यात् तर्हि सुपां कर्मत्वादयो अर्थाः संख्या चैव तथा तिङाम् इति लिखितं स्यात्, किन्तु तथा न लिखितमस्ति। धर्मिणः एव निर्देशः वर्तते सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङाम् इदमेकम्। द्वितीयं विभक्तीनां धर्मिवाचकत्व स्वीकारे एव अत्र अपि शब्दार्थः अपि शब्दस्य प्रयोग सार्थक्यम् उपपादयितुं शक्यते। यदा सुबादि विभक्तीनां कर्मादयः अर्थाः भवन्ति तदा अपि शब्देन शक्तिः कारकम् इति पक्षस्य समुच्चयः कर्तुं शक्यते। यदा द्वितीया विभक्तेः कर्मत्वम् एव अर्थः वर्तते चेत् सुपां कर्मादयः अर्थाः, अत्र कर्मपदस्य कर्मत्वम् इत्यर्थः। तर्हि सुपां कर्मत्वादयः अपि अर्थाः। अत्र अपि शब्देन कस्य समुच्चयः? कस्यापि समुच्चयः न भवति खलु। अतः अपि शब्दस्य कारिकायां प्रयोगः अनर्थकः स्यात्। आदिशब्देन वक्तुं शक्यते खलु। सुपां कर्मादयोप्यर्थः, कर्मादयः अपि अर्थाः। तर्हि आदिशब्देन कर्म करण संप्रदान इत्यादीनां ग्रहणं कर्तुं शक्यते खलु। पुनः अपि शब्दः वर्तते। तर्हि यदा शक्तिः कारकं शक्तिमत्कारकम् इति उभौ अपि पक्षौ
स्वीक्रियते तथा सति अपि शब्देन शक्तिः कारकम् इति पक्षस्य परामर्शः समुच्चयः कर्तुं शक्यते। आदौ एव यदि शक्तिः कारकं धर्मः कारकं धर्मः विभक्त्यर्थः इति पक्षः अंगीकृतश्चेत् इदानीम् आदि शब्देन अन्येषां करणत्वादि धर्माणां ग्रहणं भविष्यति। अपि शब्दस्य प्रयोगः अनर्थकः स्यात्। अपि शब्देन कस्य समुच्चयः? यदा धर्मिवाचकत्वं विभक्तीनां स्वीक्रियते तदा कर्म शब्दस्य धर्मी अर्थः आश्रयः अर्थः अपि शब्देन शक्तेः आश्रयत्व शक्तेः कर्मत्व शक्तेः करणत्व शक्तेः समुच्चयः कर्तुं शक्यते। तस्मात् सुपां कर्मादयोप्यर्था अस्यां कारिकायां कर्म शब्दस्य प्रयोगात् अपि शब्द प्रयोग स्वारस्याच्च विभक्तीनां धर्मी वाचकत्वमेव स्वीकार्यं न तु धर्म मात्र वाचकत्वम्। एवं खलु? तद् अग्रे आगच्छति। इदानीं तु शक्तिमत् कारकम् इत्यस्य समर्थनं वर्तते। अग्रे शक्तिमत् कारकम् इति पक्षोऽपि आगच्छति। शक्तिमत् कारकम् अयं पक्षः किमर्थम् अङ्गीकरणीयः इति अग्रे आगच्छति। सप्तमी पंचम्यौ कारक मध्ये आदौ एव मया उक्तं खलु सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थ भाष्य प्रामाण्यात् शक्तिः कारकम् इति पक्षः अस्ति। तर्हि मूले एव भूषणकारैः एतन् निरूपयिष्यते। तस्मात् चिन्ता मास्तु, आगच्छति। अत्र सर्वत्र प्रकृति प्रत्यार्थयोः अभेदः संसर्गः विभक्तीनां धर्मीवाचकत्वात् धर्ममात्रवाचकत्वे कर्मणि द्वितीया इति सूत्र स्वर्शभङ्गापत्तेः कर्मार्थक कृतधितादौ तथा दर्शनाच्च द्वितीयाद्यर्थक बहुव्रीहो प्राप्तोदकः इत्यादौ धर्मीवाचकत्वलाभाच्च सुपां कर्मादयोप्यर्थाः संख्या चैव तथा तिङाम् इति भाष्याच्च इति दिक् आश्रयस्यापि प्रकृत्यैव लाभात् न इदानीम् इति दिक् दिक् इति उक्तं खलु। इदानीं दिक् इति किमर्थम् उक्तम्? इतोपि विचारः करणीयः। विचारः करणीयः इत्युक्ते धर्मिवाचकत्व पक्षेपि पूर्वोक्ताः दोषाः वारयितुं शक्यन्ते। ये दोषाः दत्ताः ते सर्वेपि दोषाः वारयितुं शक्यन्ते। एवं खलु? तस्मात् दिक् इति शब्दस्य प्रयोगः। इदानीं शक्तिरेव वा कारिकायाम् अयम् अंशः अस्ति खलु। आश्रयोरब्धिरुद्देश्यं सम्बन्धः शक्तिरेव वा। शक्तिरेव वा इति अंशस्य अवतरण ग्रन्थः इदानीम् आरभ्यते। किमर्थं शक्तिरेव वा अयम् अंशः कारिकायाम् उक्तः? तर्हि शक्तिमत् कारकम् इति पक्षे अकाट्याः के दोषाः भवन्ति तत् प्रतिपादनाय इदानीं ग्रन्थः आरभ्यते। आश्रयस्यापि प्रकृत्यैव लाभात् न विभक्तिवाच्यता किन्तु आश्रयत्वमात्रं वाच्यम्। इदानीं ग्रामं गच्छति इत्यत्र द्वितीया विभक्तेः आश्रयः अर्थः इति उक्तं खलु। तर्हि सर्वत्र प्रकृत्यर्थस्य प्रत्ययार्थे अभेद संबंधेन अन्वयः विभक्तीनां धर्मी वाचकत्वात् इति किंचित् पूर्वमेव उक्तं खलु। तर्हि सर्वत्र प्रकृत्यर्थस्य प्रत्ययार्थे केन संबंधेन अन्वयः भविष्यति? अभेद संबंधेन। अत्र ग्रामं गच्छति इत्यत्र अमर्थः वर्तते आश्रयः। सः आश्रयः अनन्यलभ्यः अस्ति इति पूर्वम् उपपादितम्। अतः अनन्यलभ्यो हि शब्दार्थः इति नियमेन अनन्यलभ्ये आश्रये द्वितीया विभक्तेः शक्तिः उपेयते इति उक्तं खलु। कथंचित् आश्रयः अपि अन्यलभ्यः स्यात् तर्हि यथा अन्यलभ्ये फले द्वितीया विभक्तेः शक्तिः न स्वीक्रियते खलु। अन्यलभ्ये अन्यलभ्ये व्यापारे धातुना लभ्ये व्यापारे द्वितीया विभक्तेः शक्तिः न स्वीक्रियते। तद्वत्
अन्य लभ्ये आश्रयेपि द्वितीया विभक्तेः शक्तिः न स्यात्। तथा च इदानीं यद्दोषवारणाय सुवर्थ प्रकरणस्य आरम्भः जातः तद्दोष तादवस्थ्यं स्यात्। कस्य दोषस्य वारणाय सुवर्थ प्रकरणस्य आरम्भः? स्वादीनां स्वार्थिकत्वापत्ति वारणाय। स्वादीनां स्वार्थिकत्वापत्ति वारणाय सुवर्थ प्रकरणस्य आरम्भः। इदानीं द्वितीया विभक्तेः आश्रयोऽपि अर्थः न सम्भवति, आश्रयस्यापि प्रकृत्या एव लाभात्। यतोहि ग्रामं गच्छति इत्यत्र ग्राम पदार्थस्य अमर्थ आश्रयेन साकम् अभेद संबंधेन अन्वयः क्रियते खलु। ग्राम पदार्थ यदि ग्राम शब्देन लभ्यः तर्हि तदभिन्नः तत् अभिन्नः आश्रयः अपि ग्राम शब्देन लभ्यः न वा? लभ्य एव। यदि एवमस्ति तथा एटीएम वत् भवति, यतः आइस्क्रीम निःसरति। एटीएम वत् न यन्त्रं न दृष्टमस्ति, आइस्क्रीम ततः निःसरति खलु। इदानीं किञ्चित् आइस्क्रीम वर्तते, तस्य किमपि नाम भवतु, तद् यदि यन्त्रात् निःसरति तर्हि तदभिन्नम् आइस्क्रीम इत्यपि निःसरति न वा? निःसरति खलु। आइस्क्रीम इत्यस्यापि भिन्नानि भिन्नानि नामानि भवन्ति खलु। हरिला, भेनिला इति उच्यते। भेनिला, भेनिला यदि यन्त्रात् निःसरति तर्हि भेनिला अभिन्नम् आइस्क्रीम यन्त्रात् निःसरति न वा? यदि ग्राम पदार्थः ग्राम शब्देन लभ्यः वर्तते तर्हि ग्राम अभिन्नः आश्रयः ग्राम शब्देन लभ्यः अस्ति न वा? अतः आश्रयोऽपि द्वितीयान्यः यः ग्राम शब्दः तेन लभ्य एव वर्तते। तस्मात् आश्रयस्यापि अनन्य लभ्यत्वाभावात् तदंसे शक्तिः न स्यात्। एवं आदौ ग्राम शब्दात् ग्राम पदार्थः उपस्थितः ततः परम् अम् इति विभक्ते आश्रयः उपस्थितः, एवं ततः परम् उभयोः सम्बन्धः। एवं तर्हि कथं पूर्वं ग्रामपदोपस्थितौ तदभिन्नः आश्रयः प्रतीयते? एवं इदानीं शब्दः सिद्धः वर्तते, प्रयोगः अपि अनादिकालात् सिद्धः वर्तते, एवं खलु। इदानीं यः प्रयोगः सिद्धः वर्तते तस्य प्रयोगस्य साधुत्वान्वाख्याय अस्माभिः शाब्दबोधः अथ च पदार्थोपस्थितिः वाक्यार्थबोधः विचार्यते। अन्यथा देवदत्तः ग्रामं गच्छति इत्यत्र पदेन वर्णाः विद्यन्ते, वाक्यस्वव्यवान च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन, न काचित् प्रकृतिः अस्ति, न कश्चन प्रत्ययः वर्तते, अखण्डं वाक्यमस्ति। तदानीं तु एषा सर्वापि प्रक्रिया निरर्थिका भवति खलु, भवति न वा? अतः प्रयोगः सिद्धः वर्तते, ग्राम शब्दात् द्वितीया विभक्ति आगता अस्ति, ग्रामम् इति रूपं निष्पन्नं वर्तते। एवञ्च निष्पन्नस्य शब्दस्य सुबन्तस्य अस्माभिः अर्थः चिन्तनीयः। तर्हि अत्र अम् विभक्तेः अर्थः यदि आश्रयः वर्तते चेत् ग्राम पदार्थस्य आश्रये अभेद संबंधेन अन्वयः वक्तव्यः। तदा विचारः स्यात् द्वितीया विभक्तेः अर्थः आश्रयः कथं भवितुमर्हति? तर्हि अनन्यलभ्यो हि शब्दार्थ इति न्यायेन द्वितीया विभक्तेः अर्थः आश्रयः, एवं खलु। इदानीं आश्रयस्य अनन्यलभ्यत्वं न संभवति, यतोहि ग्राम पदार्थः यदि द्वितीयान्य ग्राम शब्देन लभ्यः चेत् ग्रामाभिन्नः आश्रयः अपि ग्राम शब्देन लभ्य एव। तस्मात् आश्रयस्य अनन्य लभ्यत्वाभावात् तत्र द्वितीया विभक्तेः
शक्ति ही न संभवति इति एकः दोषः। किम किम? हाँ, अन्य पदेन प्रकृति भिन्नः इति ग्राह्यः अस्ति। एवं सत्यं, किंतु कुत्र यदा काचित् गतिः न स्यात् तदा एव कल्पयितुं शक्यते खलु। यत्र गतिः भवेत् द्वितीया विभक्तेः अर्थः आश्रयः आश्रयत्वं वा कर्मत्वं वा इति विचारः अस्ति खलु। अत्र यद्यपि आश्रयः द्वितीया विभक्तेः अर्थः कल्पयितुं शक्यते, किंतु तदानीं द्वितीया विभक्तेः स्वार्थिकत्वमेव स्यात्, प्रकृत्यर्थ बोधकत्वमेव द्वितीया विभक्तेः स्यात्। कारक प्रकरणं किमर्थम् आरब्धम् अस्ति? स्वार्थिकत्व वारणाय, एवं खलु। तर्हि इदानीं तत्र द्वितीया विभक्तेः इदानीं यदा पंचकं प्रातिपदिकार्थ इति आश्रियते तदा द्वितीया विभक्तेः कर्मणि अर्थे शक्ति स्वीक्रियते चेत् कर्म तु प्रातिपदिकार्थ एव भवति, तदा द्वितीया विभक्तेः द्योतकत्वं स्वीक्रियते खलु। तर्हि तस्मिन् पक्षे द्वितीया विभक्तेः प्रकृत्यर्थापेक्षया अन्यः कोऽपि अर्थः न भवति। इदानीं तु विभक्तीनां वाचकत्वपक्षः समर्थनीयः वर्तते। वाचकत्वं कदा स्यात्? यदा प्रकृत्यर्थापेक्षया अन्यः कश्चन अर्थः प्रत्ययेन उच्येत तदा एव वाचकत्वपक्षः। द्योत्यार्थमादाय वाचकत्वपक्ष सपक्षस्तु अन्यः वर्तते एव, द्योतकता पक्षस्तु एकः पृथक् वर्तते। तद् नामार्थ प्रकरणे पंचकं प्रातिपदिकार्थः इति निरूपणावसरे स्वयमेव ग्रन्थिकृता वक्ष्यते। अतः सः पक्ष इदानीम् अस्ति। अयं सर्वोऽपि विचारः कस्मिन् पक्षे? विभक्तीनां वाचकत्व पक्षे। वाचकत्व पक्षेपि यदि द्योतकत्वम् आगतं चेत् दोषः न अवगतम्। तर्हि प्रकृत्या यद्यपि आश्रयः उक्तः भवति तस्मिन् आश्रये द्वितीया विभक्तेः शक्तिः वक्तुं शक्यते, तथापि इदानीं द्वितीया विभक्तेः स्वार्थिकत्वमेव स्यात्। तस्य प्रकृत्यर्थापेक्षया अन्यार्थ वाचकत्वाभावेन वाचकत्व व्यवहारः तस्मिन् न स्यात्। इदम् एकं। द्वितीयम्, अत्र विचारः अस्ति द्वितीया विभक्तेः आश्रयः अर्थः आश्रयत्वं वा अर्थः। आश्रयः अर्थः भवति तदा द्वितीया विभक्तेः स्वार्थिकत्वापत्तिः, आश्रयत्वम् अर्थः भवति तदा वाचकत्वं भवति द्वितीया विभक्तेः, एवं खलु। तर्हि शक्तिः द्वितीया विभक्तिः वाच्या इति पक्ष स्वीकारे वाचकत्व पक्षस्य समर्थनं भवति। शक्तिमान आश्रयः द्वितीया विभक्तेः वाच्यः इति पक्ष स्वीकारे द्वितीया विभक्तेः द्योतकत्व पक्षः आयाति। वाचकत्व पक्षे तु द्योतकत्वं दोषावहं वर्तते इति कृत्वा इदानीम् आश्रयः द्वितीया विभक्तेः अर्थः न स्वीकरणीयः। अवगतम्? इदमेकं। द्वितीयं, यदि आश्रयः द्वितीया विभक्तेः अर्थः स्वीक्रियते, इदमेकम् अवगतं खलु। द्वितीयं वदामि, द्वितीयं दोषं वदामि। आश्रयः द्वितीया विभक्तेः अर्थः, तर्हि तस्मिन् आश्रये ग्रामस्य अभेदान्वयः। तर्हि इदानीम् आश्रयस्य कुत्र अन्वयः? आश्रयस्य संयोगे फले अन्वयः, एवं खलु। वृत्तित्व संबंधेन ग्रामाभिन्न आश्रय वृत्ति यः संयोगः तदनुकूलो व्यापारः इति बोधः करणीयः खलु। तर्हि ग्रामस्य कुत्र अन्वयः? फले अन्वयः। यदि ग्रामस्य अन्वयः भवति चेत् आश्रयस्यापि अन्वयः जातः, आश्रयस्य अन्वयः भवति चेत् तदभिन्नस्य ग्रामस्यापि अन्वयः जातः न वा? जातः खलु। तर्हि यदि नामार्थस्य क्रियायाम् अन्वयः एवं यदि स्वीक्रियते, इदानीम् आश्रयः अपि कीदृशः वर्तते? नामार्थ एव। तर्हि नामार्थस्य यदि क्रियायाम् अन्वयः अङ्गीक्रियते चेत् भट्टाचार्यैः व्युत्पत्तिवादे देवदत्तेन पच्यते इत्यस्य स्थाने देवदत्त पच्यते
ओदनः पच्यते इत्यस्य स्थाने विसर्गरहित ओदन पच्यते इति प्रयोगस्यापि आपत्तिः दत्ता वर्तते। नामार्थ धात्वर्थयोः विभक्त्यर्थम अंतरेण साक्षात् भेद संबंधेन अन्वयः अवित्पन्नः। यदि तथा न स्वीक्रियेत तथा सति देवदत्तेन पच्यते इत्यस्य स्थाने देवदत्ता पच्यते। अत्र देवदत्त नामार्थस्यापि कर्तृता संबंधेन पाकक्रियायाम् अन्वयः अबाधितः इति कृत्वा देवदत्तेन पच्यते इत्यस्य स्थाने देवदत्तः पच्यते। अत्र तु यह विभक्ति अर्थ आश्रयः स आश्रयः नामार्थभूत एव वर्तते। तर्हि नामार्थस्यैव साक्षात् वृत्तित्व संबंधेन क्रियायाम् अन्वयः अंगीक्रियते खलु। तर्हि देवदत्तेन पच्यते इत्यस्य स्थाने देवदत्त पच्यते इति प्रयोगस्य आपत्तिः कुतो न स्यात् इति अपरः दोषः। यद्यपि अयं दोषः शक्तिमत्कारकम् इति पक्षे वारयितुं शक्यते। शक्ति कारकम इति पक्षे ये दोषाः वर्तन्ते, शक्ति कारकम इति पक्षा स्वीकारे ये दोषाः वर्तन्ते ते सर्वेपि दोषाः शक्तिमत् कारकम इति पक्षे निराकर्तुं शक्यन्ते। न शक्यन्ते इति तु न, किन्तु शक्ति कारकम इति पक्षे केवलं भाष्यं प्रमाणं वर्तते। सप्तमी पंचम्यौ कारक मध्ये इति भाष्यं प्रमाणमस्ति। तद् भाष्यं तु निराकर्तुं न शक्यते। तस्मात् शक्ति कारकम अयं पक्षः सिद्धान्तः भवति। अत्र कथं दोषवारणं तर्हि उच्यते नाम अत्र यदि देवदत्तेन पच्यते इत्यादि स्थले देवदत्तः पच्यते इति प्रयोगस्य आपत्तिः दीयते खलु। नामार्थ देवदत्तस्यापि कर्तृता संबंधेन पाकक्रियायाम् अन्वयः उच्यते। तर्हि नामार्थ प्रकारक पच धात्वर्थ विशेष्यक शाब्दबोधः भवति खलु। तर्हि नामार्थ प्रकारक पच धात्वर्थ विशेष्यक शाब्दबोधं प्रति प्रकारता संबंधेन सुप्रत्यय प्रकृतिजन्योपस्थितिः कारणम्। अत्र कश्चन सुप्रत्ययः नास्ति, अतः सुप्रत्ययजन्य प्रकृत्युपस्थिति रूप कारणस्य अभावात् देवदत्त प्रकारक पच धात्वर्थ क्रिया विशेष्यक शाब्दबोधः आपादयितुं न शक्यते। तस्मात् देवदत्तेन पच्यते इत्यस्य स्थाने देवदत्तः पच्यते इति वाक्यस्य प्रामाण्यापत्तिः न भविष्यति। अवगतम्? तर्हि सः दोषः वारितः खलु। तर्हि शक्तिमत् कारकं यदा द्वितीया विभक्तेः आश्रयः अर्थः वर्तते तस्मिन् पक्षे ये दोषाः वर्तन्ते ते सर्वेपि दोषाः वारयितुं शक्यन्ते, तत्र न क्लेशः। किन्तु अग्रे गत्वा भूषण सारकारैरेव इमान् सर्वान् पक्षान् उपस्थाप्य अग्रे सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थ भाष्य प्रामाण्यात् शक्तिः कारकम् इति पक्षः उपस्थापितः वर्तते। भाष्य प्रामाण्यात् यदि शक्तिरेव कारकं शक्तिः कारकम अयमेव पक्षः भाष्यकारी सिद्धान्तितश्चेत् स पक्षः निराकर्तुं न शक्यते। तस्मात् शक्तिः कारकम अयमेव पक्षः अस्माभिः स्वीक्रियते। अतः वैयाकरणानां मतेऽपि विशिष्य नव्यानां कर्मत्वं द्वितीयार्थः उच्यते न वा। ग्रामं गच्छति इत्यत्र अमर्थकर्मत्वे ग्रामस्य अन्वयः इति उच्यते न वा। उतः उच्यते यतोहि शक्तिः कारकम अयमेव पक्षः सिद्धान्तः वर्तते, शक्तिमत्कारकं नास्ति। किंच कौण्डभट्टैः अग्रे आकृत्यधिकरण यदा शक्तिः कारकम् इति पक्षः स्वीक्रियते तदा आकृत्यधिकरणेन साकं विरोधः न भवति। यदा शक्तिमत्कारकम् इति पक्षः स्वीक्रियते तदा मीमांसकानां यत् आकृत्यधिकरणं वर्तते तेन अधिकरणेन साकं वैयाकरणानां विरोधः अपि स्यात्। तर्हि शक्तिः कारकम् इति पक्षे भाष्यमपि प्रमाणं वर्तते, नैयायिकैः साकमपि विरोधः न वर्तते। यतोहि नैयायिकानां नये द्वितीया व्युत्पत्तिवादस्य द्वितीया कारकं भवद्भिः दृष्टमस्ति न। द्वितीयायाः कर्मत्वमर्थः कर्मणि द्वितीया इति सूत्रे कर्मपदस्य कर्मत्व परत्वात् इति अस्ति व्युत्पत्तिवादे। तत एव आरब्धं। तर्हि इदानीं नैयायिकैः साकमपि विरोधः न वर्तते।
मीमांसकैः साकमपि न विरोधः वर्तते जातिशक्तिवादीनां मीमांसकानां नये पदानां जातौ शक्तिः अस्ति खलु कर्मपदस्यापि कुत्र शक्तिः कर्मत्वे शक्तिः अतः द्वितीया विभक्त्यर्थः कर्मत्व शक्तिरेव वर्तते अत्र भाष्यमपि प्रमाणं भवति तस्मात् अयं पक्षः सिद्धान्तितः वर्तते पठन्तु अद्य समापनीयमस्ति श्वः वा पठन्तु पठन्तु आश्रयस्यापि प्रकृत्यैव लाभात् अग्रे दर्शितः अस्ति इतोपि महान् विषयः अवशिष्टः वर्तते सुपां कर्मादयोप्यर्थः संख्या चैव तथा तिङां प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा तत्र पर्यन्तं पाठनीयम् तदनन्तरं कश्चन अनन्तरम् एवं वदन्तु आश्रयस्यापि प्रकृत्यैव लाभात् न विभक्ति वाच्यता किन्तु आश्रयत्व मात्रं वाच्यं तदेव च तादात्म्येन अवच्छेदकम् एवञ्च इदानीं शक्तिः कारकम् इति पक्षमागतं खलु इति पक्षः आगतः खलु तर्हि शक्तिकारकम् इति पक्षे द्वितीया विभक्तेः कः अर्थः आश्रयत्वम् अर्थः तर्हि शक्यं भवति आश्रयत्वं तर्हि पूर्वं तु अखण्डोपाधिभूतम् आश्रयत्वं शक्यतावच्छेदकम् इति उक्तं खलु इदानीं तु आश्रयत्वत्वं शक्यतावच्छेदकं वक्तव्यं भवेत् तर्हि उच्यते आश्रयत्वत्वं शक्यतावच्छेदकं न भवति द्वितीयायाः आश्रयत्व शक्यत्व पक्षेपि आश्रयत्वं न आश्रयत्वत्वं न शक्यतावच्छेदकम् अपितु तादात्म्य संबंधेन आश्रयत्वमेव शक्यतावच्छेदकं वर्तते आश्रयत्वं शक्यं तादात्म्य संबंधेन आश्रयत्वं शक्यतावच्छेदकं भवति तदेव च तादात्म्येन अवच्छेदकम् करणतृतीयायाश्च व्यापारो तादात्म्य संबंधेन उद्देश्य विधेय भावोपि स्वीक्रियते तादात्म्य संबंधेन अवच्छेद्यावच्छेदक भावः अपि स्वीक्रियते अयं गौः गोत्वा अयं गौः गोत्वा इति अनुमान प्रयोगः कृतः अत्र गो व्यक्तेः तादात्म्येन साध्यता वर्तते गोत्वं न साध्यते अपितु तादात्म्य संबंधेन इदमी गो पदार्थ एव साध्यते तर्हि तादात्म्य संबंधेन वस्तुतः इदम पदवाच्यं किम् अस्ति गो पदार्थ एव तत्र इदमम् उद्दिश्य इदमम् इत्युक्ते इदम पदार्थम् उद्दिश्य तादात्म्येन गो पदार्थः साधनाय अयं गौः गोत्वात् इति अनुमान प्रयोगः कृतो वर्तते नैयायिकैः मथुरानाथ तर्कवागीशैः अथ च जगदीश तर्कालंकारैः दिधितिकारैश्च तादृशः प्रयोगः समर्थितः वर्तते तर्हि तादात्म्य संबंधेनापि क्वचित् विधेयता अंगीक्रियते तदवत् अत्रापि तादात्म्य संबंधेन आश्रयत्वनिष्ठ शक्यतायाः अवच्छेदकम् आश्रयत्वं वर्तते अतः आश्रयत्वमेव शक्यम् आश्रयत्वमेव तादात्म्य संबंधेन शक्यतावच्छेदकम् करणतृतीयायाश्च व्यापारोऽपि पंचम्याः करणतृतीयायाश्च व्यापारोऽपि करणतृतीयायाः व्यापारः आश्रयत्वञ्च शक्यं वर्तते पंचम्याः विभागमात्रम् पंचम्याः विभागमात्रं पंचम्याः केवलं विभाग एव शक्यः वर्तते विभागाश्रयः न शक्यः चतुर्थ्याः उद्देश्यत्वमात्रम् चतुर्थ्याः उद्देश्यत्वम् इत्युक्ते धर्म एव चतुर्थ्याः शक्यः वर्तते एवकारेण धर्मिणः व्यवच्छेदः धर्मी न शक्यः अतएव आकृत्यधिकरणमपि न विरुध्यते अतएव इदानीं सर्वासां विभक्तीनां
आश्रयत्वादि धर्म एव अर्थः वर्तते इति स्वीकारादेव आकृत्यधिकरणेन साकं विरोधः न वर्तते। आकृत्यधिकरणे पदानां व्यक्तिः वाच्या वर्तते जाति वा इति विकल्प्य पदानां व्यक्तिरेव वाच्या वर्तते। यतो हि गाम आनय इत्युक्ते व्यक्तिरेव गाम आनय इत्यादौ आनयन क्रिया निरूपित कर्मत्वं व्यक्तौ एव संभवति, जातौ न संभवति। तस्मात् गाम आनय, गाम पश्य इत्यादि स्थले आनयनादि क्रिया निरूपित कर्मत्वस्य व्यक्तौ एव सत्वात् जातौ च बाधितत्वात् पदानां जातिः न वाच्या वर्तते अपितु व्यक्तिरेव वाच्या वर्तते इति पूर्व पक्षे प्राप्ते। आकृत्यधिकरणे मीमांसकैः उच्यते यदि पदानां व्यक्तिः वाच्या स्यात् तर्हि शुक्ल व्यक्तौ शुक्लः कश्चन शुक्लः गौः उत्पन्नः, गो शब्दः पुंसि अपि वर्तते स्त्रीलिङ्गे अपि वर्तते। कश्चन गो शब्दः शुक्लः उत्पन्नः, तर्हि इदानीं शुक्ले उत्पन्नस्य गोः कृष्णे गवि प्रयोगः न स्यात्। प्रयोगः भवति खलु, यदा शुक्लः गौः उत्पद्यते तदा तस्य कृते गो शब्दस्य प्रयोगः भवति न वा? तर्हि गो शब्दस्य कस्यां व्यक्तौ शक्तिग्रहः जातः? शुक्ल गो व्यक्तौ शक्तिग्रहः जातः। इदानीं शुक्ल गो व्यक्तौ शक्तिं ग्रहवतः पुरुषस्य कृष्ण गो व्यक्तौ गो शब्दस्य प्रयोगः भवति न वा? भवति खलु, किन्तु शक्तिग्रहस्तु न वर्तते। शक्तिग्रहस्तु कृष्ण गो व्यक्तौ एव गो शब्दस्य अस्ति। शुक्ल गो व्यक्तौ गो शब्दस्य शक्तिग्रहः न वर्तते। तथापि सः पुरुषः कृष्ण गो व्यक्तेः कृते अथ च शुक्ल गोः व्यक्तेः कृते सर्वासां गो व्यक्तीनां कृते गो शब्दस्य प्रयोगं कुरुते। तादृश स्थले व्यभिचारः वर्तते। शक्तिग्रहस्तु एकस्यां व्यक्तौ अस्ति, अपरस्यां व्यक्तौ शक्तिग्रहः न वर्तते। शक्तिग्रहाभावेपि उपस्थितिः गोपदार्थो उपस्थितिः भवति इति कृत्वा कारणाभावेपि कार्यस्य सत्वात् व्यतिरेक व्यभिचारः। एवमेव यदि व्यक्तौ शक्तिः स्वीक्रियेत तर्हि व्यक्तयः अनन्ताः वर्तन्ते। अनन्तासु व्यक्तिषु शक्ति स्वीकारे शक्यतावच्छेदकमपि अननुगतानाम् अनन्तानां धर्माणां शक्यतावच्छेदकत्वं स्वीकरणीयम्। अनन्तासु व्यक्तिषु च शक्तिः स्वीकरणीया। तथापि लोके कियत्यः गावः व्यक्तयः वर्तन्ते इति अस्माभिः ज्ञातुं न शक्यते। अतः यदि 2000 गो व्यक्तिषु शक्तिग्रहः जातश्चेत् अवशिष्टा या गो व्यक्तिः वर्तते तत्र शक्तिग्रहः न जातः इति कृत्वा पुनः व्यभिचारस्य। तर्हि अनन्तासु गो व्यक्तिषु शक्तिग्रहः, यस्यां व्यक्तौ शक्तिग्रहः न वर्तते तस्याः अपि व्यक्तेः गो शब्देन बोधो भवति इति कृत्वा व्यभिचारः तद्
व्यभिचार वारणाय च कश्चन यत्नः करणीयः स्यात् तदपेक्षया जातौ एव शक्तिः गो शब्दस्य स्वीकरणीया। तत्र प्रश्नस्य जातौ शक्तिः स्वीक्रियते चेत् गाम् आनय इत्यादौ आनयन क्रिया निरूपित कर्मत्वं जातौ तु न संभवति जातेः अमूर्तत्वात्। तर्हि तत्र जाति विशिष्ट व्यक्तिः गोपदवाच्यः इति मध्ये एकः कश्चन तटस्थस्य पक्षः आगतः। एवञ्च जाति विशिष्ट व्यक्तिः गो शब्दस्य वाच्यः वर्तते। गामानय इत्यादि स्थले गोत्वे आनयन क्रिया निरूपित कर्मत्वं न संभवति तदा व्यक्तौ आनयन क्रिया निरूपित कर्मत्वं स्वीकार्यम् एवं खलु। तर्हि इदं जाति विशिष्ट व्यक्ति शक्तिवादीनाम् इदं मतं। तन्मत खंडनाय मीमांसकैः आकृत्यधिकरणे जाति विशिष्ट व्यक्तौ शक्ति यदि स्वीक्रियते चेत् विशेषणं भवति जाति ही विशेषणं भवति। तर्हि नागृहीत विशेषणासक्तिर् नागृहीत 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 विशेषणाशक्तिः नागृहीत विशेषणा शक्ति विशेष्ये नागृहीत विशेषणा बुद्धिः विशेष्यम् उपजायते। यदि विशेषणे शक्तिग्रहः न जातः चेत् विशेष्ये शक्तिग्रहः न करणीयः न भवितुमर्हति इति न्यायेन। तर्हि विशिष्ट जाति विशिष्ट व्यक्ति शक्तिवादिभिरपि गवादि शब्दस्य पूर्वं कुत्र शक्तिः स्वीकरणीया गोत्व जातौ। तथा सति विशेष्यं नाभिधागच्छेत् क्षीण शक्ति विशेषणे। यदि शक्ति जातौ अंगीकृता चेत् सा शक्ति विशेष्ये भवितुं न अर्हति। विशेष्यं न अभिधागच्छेत् क्षीण शक्ति विशेषणे। यदि अभिधा विशेषणं बोधयति तर्हि विशेष्यं बोधयितुं न शक्नोति। विशेषण बोधनेनैव अभिधायाः बोधकत्व रूपा शक्तिः क्षीणा वर्तते। अतः विशेष्यं न अभिधागच्छेत् क्षीण शक्तिः विशेषणे इति न्यायेन व्यक्तौ पदानां शक्तिः स्वीकर्तुं न शक्यते। यदि शक्तिः स्वीक्रियते तदापि सा शक्तिः अभिधा विशेषणं बोधयित्वा सामर्थ्य क्षीणा भवति। अतः विशेष्य भूतां व्यक्तिं वा न बोधयिष्यति। तर्हि यदि व्यक्तेः बोध एव न भवति चेत् व्यक्तौ शक्ति स्वीकारः किमर्थं? तस्मात् जातौ एव शक्तिः सर्वेषां पदानां जातौ एव शक्तिः स्वीकरणीया। गामानय इत्यादि स्थले तु गोत्व जातौ आनयनादि क्रिया निरूपित कर्मत्वं न संभवति। अतः आनयनादि क्रिया निरूपित कर्मत्वोपपत्त्यर्थं जात्या व्यक्तेः आक्षेपः। एवञ्च आक्षिप्तायां व्यक्तौ आनयनादि क्रिया निरूपित कर्मत्वस्य संभवात् गामानय व्रीहीन् अवहन्ति पशुम् आलभेत इत्यादि स्थले तत्तत् क्रिया निरूपित कर्मत्वं जात्या आक्षिप्तायां व्यक्तौ संभवति। अतः आकृतिरेव पदानां वाच्या इति आकृत्यधिकरणे मीमांसकैः सिद्धान्तः कृतः। यदि सुविभक्तेः धर्मिवाचकत्वं भवद्भिः अंगीक्रियते चेत् आकृत्यधिकरणे सर्वेषां पदानाम् आकृतौ शक्तिः सिद्धान्तिता वर्तते। सः सिद्धान्तः भवतां वैयाकरणानां भवद्भिः वैयाकरणैः साकं सत्सिद्धान्तः
विरुध्येत। तस्मात् भवद्भिः वैयाकरणैः अपि आकृत्यधिकरणानुरोधेन सुविभक्तीनां शक्तौ एव शक्तिः, शक्तौ इत्युक्ते आश्रयत्व शक्तौ एव शक्तिः स्वीकरणीया, न तु शक्तिमती। एवं खलु? किं किं जात्याकृत्य तत्र यत्र जात्याकृति व्यक्तयस्तु पदार्थाः तत्र जाति आकृत्योर मध्ये भेदः वर्तते। आकृति इत्युक्ते अवयव संस्थान, आपके जो शरीर का जो बनावट है वो जो है आकृति। अत्र जात्याकृत्योः भेदः नास्ति। आकृत्यधिकरण इत्यत्र आकृति इत्युक्ते अवयव संस्थानं न, आकृति इत्युक्ते जातिः। जात्याकृति व्यक्तयस्तु पदार्थाः इति सूत्रे जाति शब्दस्यापि प्रयोगः वर्तते, आकृति शब्दस्यापि प्रयोगः। अतः तत्र आकृतिः अवयव संस्थानं, न तु आकृतेः जाति रूपत्वम् अंगीक्रियते। आकृत्यधिकरणे आकृतिस्तु जातिरेव, अतः जातौ एव शक्तिः। हाँ, अतएव आकृत्यधिकरणमपि न विरुध्यते इति अभिप्रत्य आह शक्तिरेव वा इति। षण्णामपि इति शेषः। हाँ, शेषे षष्ठी इति सूत्रात् तस्याः सम्बन्धमात्रं वाच्यम्। हाँ, इदानीं प्रसंग संगत्या एक प्रवाह पतितत्वेन कारक विभक्तेः अर्थं निरूप्य इदानीं षष्ठी विभक्तेः अपि अर्थं वदति। षष्ठी विभक्तेः अर्थः शेष षष्ठी विभक्तेः अर्थः संबंधः। कारक षष्ठी विभक्तेः अर्थस्तु शक्तिरेव, कर्तृत्व शक्तिः, कर्मत्व शक्तिः। यत्र कर्तरि षष्ठी विधीयते तत्र कर्तृत्व शक्तिः, यत्र कर्मणि षष्ठी विधीयते तत्र कर्मत्व शक्तिः। किन्तु शेष षष्ठ्याः संबंधः अर्थः, सः संबंधः क्वचित् सामान्य रूपः, क्वचित् विशेष रूपः। मातु स्मरति इत्यादौ शेष षष्ठ्याः सामान्य रूपः अर्थः संबंधः। कर्मादीनामपि संबंध मात्र विवक्षायां, संबंध सामान्य विवक्षायां षष्ठी वर्तते खलु। तर्हि कर्मादीनामपि संबंध मात्र विवक्षायां षष्ठी। मातुः स्मरति, मातुः स्मरति इत्यत्र शेष षष्ठ्याः संबंध सामान्यमर्थः, राज्ञः पुरुषः इत्यत्र शेष षष्ठ्याः संबंध विशेषः, स्वस्वामी भाव रूप संबंध विशेषः अर्थः। तर्हि शेष षष्ठ्याः संबंध मात्रमर्थ, मात्र अत्र मात्र शब्देन संबंधिनः व्यवच्छेदः। संबंध एव अर्थः, न तु संबंधी। धर्मी वाचकत्व पक्षे यथा अन्यासां विभक्तीनां धर्मी वाचकत्व पक्षे धर्मी अर्थात् कर्मत्व धर्म विशिष्टः आश्रयः धर्मी द्वितीया विभक्तेः अर्थः। तद्वत् षष्ठी विभक्तेः अपि धर्मी अर्थस्य, धर्मी च धर्मः अस्ति संबंधः, धर्मी संबंधी अर्थस्य। अतः धर्मी रूपः संबंधी अर्थः न वर्तते, अपितु धर्म एव अर्थः इति बोधनाय मात्र शब्दस्य प्रयोगः कृतो वर्तते। संबंध मात्रमर्थः। मात्र शब्देन कस्य व्यावृत्तिः? संबंधिनः व्यावृत्तिः भवति। उत इदानीं शेष षष्ठ्याः संबंधार्थकत्वं कुतो भवति? तर्हि उच्यते शेषे षष्ठी इति सूत्रेण षष्ठी विभक्ति विधीयते। शेष पदार्थश्च कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामी भावादि संबंधः शेषः। तत्र अर्थे षष्ठी विधानात् इदानीं कारक प्रातिपदिकार्थ व्यतिरिक्तस्य स्वस्वामी भावादि संबंधस्य षष्ठ्यर्थत्वं लभ्यते। अवगतम्? हाँ, संबंध विशेषः। हाँ, आदिपदेन संबंध सामान्यमपि गृह्यते। कारक षष्ठ्याः तु शक्तिरेव इति। हाँ, सप्तमी पंचमी कारक मध्ये इति सूत्रे शक्तिः कारकम् इति पक्षस्य भाष्ये दर्शनात्। हाँ, इदानीं सप्तमी पंचम्यौ कारक मध्ये इति सूत्रे
भाष्ये शक्ति कारकम अयमेव पक्षः सिद्धांतितो वर्तते। कुतः? सप्तमी पंचम्यौ कारक मध्ये अत्र कारक शब्दस्य अर्थः शक्तिः। तर्हि शक्त्योर्मध्ये यौ कालाध्वानौ तद्वाचकात् शब्दात् पंचमी सप्तम्यौ भवतः। यथा देवदत्तः अद्य भुक्त्वा द्वयहति द्वयहनाद् वा भुङ्क्ते। सिद्धांत कौमुद्याम् इदमेव उदाहरणं दत्तमस्ति खलु। अद्य भुक्त्वा भोक्ता अस्तु। तर्हि अत्र यदि शक्तिवत् कारकम् अयं पक्षस्य तथा सति मध्य शब्दः वर्तते खलु। मध्य शब्दः अवधि सापेक्षः। कारक शब्दस्य अर्थः यदा शक्तिः भवति तदा अर्थः भवति शक्तिद्वय मध्ये यौ कालाध्वानौ। कालाध्वनोरत्यन्त संयोग इत्यतः कालाध्वन इत्यस्य अनुवृत्तिः। तर्हि शक्तिद्वय मध्ये यौ कालाध्वानौ तद्वाचकात् प्रातिपदिकात् पंचमी सप्तम्यौ भवतः इति सूत्रस्य अर्थः। यदि कारक शब्दस्य अर्थः शक्तिमत् स्यात् तथा सति देवदत्तः अद्य भुक्त्वा द्वयहनात् द्वयहनि वा भोक्ता इति प्रयोगः न स्यात्। अत्र पंचमी सप्तम्यौ न स्याताम्। कुतः? अद्य भुक्त्वा इत्यत्र अक्त्वा प्रत्ययः वर्तते खलु। अक्त्वा प्रत्ययः समानकर्तृकयोः पूर्वकाले इति सूत्रेण अक्त्वा प्रत्ययः विधीयते। तर्हि यदा समानकर्तृकत्वं स्यात् तदा एव अक्त्वा प्रत्ययः भवेत् खलु। तर्हि अद्य इत्युक्ते एतत्कालिक भोजन क्रिया निरूपितं कर्तृत्वम् एवञ्च दिनद्वयानन्तर भोजन क्रिया निरूपित कर्तृत्वम् एकत्रैव स्यात् तदा एव समान कर्तृकत्वं वक्तुं शक्यते। तदा एव अक्त्वा प्रत्ययः। यदि पृथक् पृथक् स्यात् तर्हि अक्त्वा प्रत्ययः स्वीकर्तुं न शक्यते। तस्मात् उपाधि भेदादपि अत्र भेदः वक्तुं न शक्यते। उपाधि कृत भेदः अत्र न विवक्षितो अस्ति। एवं खलु। शक्तिमत् कारकम् इति पक्षे शक्तिमत् कारकम् यदि स्वीक्रियते तर्हि उभयोः क्रिययोः कर्ता एक एव भवति देवदत्तः। यदा एकः भवति तर्हि एकस्मिन् पदार्थे अवधि सापेक्ष्य मध्य पदार्थत्व संगतिः न भवति। यदा एक एव अस्ति तदा देवदत्त मध्ये इति वक्तुं शक्यते। मध्यत्वं कदा संभवति? यदा द्वौ पदार्थौ भवतः तदा द्वयोर्मध्ये। मध्य शब्दः अवधि सापेक्षः खलु। तर्हि एकः मध्य पदार्थस्य एकः अवधि स्यात् अपरोपि अन्यः पदार्थः स्यात् तर्हि द्वयोः पदार्थयोः मध्यत्वं संभवति। एकस्मिन् पदार्थे मध्यत्वं न संभवति। तर्हि यदि कारक सप्तम्यौ सप्तमी पंचम्यौ कारक मध्ये कारक इत्यस्य यदि शक्तिमान् अयम् अर्थः स्यात् कर्ता तर्हि कर्ता तु एक एव वर्तते। एकस्मिन् कर्तरि मध्यत्वं न संभवति। तस्मात् अत्र कर्तृद्वयस्य मध्यत्वाभावेन द्वयः शब्दात् सप्तमी पंचम्यौ न स्याताम्। अतः अत्र शक्तिः कारकम् अयं पक्षः अंगीकृतो वर्तते। तथा च कर्तृत्व शक्तिः भिद्यते निरूपक भेदात्। धर्मी भेदः न वक्तुं शक्यते निरूपक भेदात्। यतो हि निरूपक भेदात् यदि धर्मी भेदः स्यात् तर्हि अक्त्वा प्रत्ययः न स्यात्।
अक्त्वा प्रत्ययस्य उपपत्त्यर्थम एक एव कर्ता अस्ति धर्मी वर्तते इति अंगीकरणीयमेव। तत्रापि इदं वक्तुं शक्यते स्म यत् निरूपक भेदात् धर्मी भेदः वर्तते, अतः क्रियारूप निरूपक भेदेन अद्य या क्रिया वर्तते सा भिन्ना, दिनद्वयानन्तरं जायमाना या क्रिया वर्तते सा क्रिया भिन्ना। तर्हि कर्तृत्व निरूपिका या क्रिया वर्तते सा क्रिया तो भिन्ना भिन्ना अस्ति, अतः निरूपक भेदात् कर्तरि अपि भेदः अंगीकर्तुं शक्यते स्म किन्तु यदा भेदः स्यात् तर्हि तस्याः क्रियायाः कर्ता भिन्नः, अस्याः क्रियायाः अद्य या भोजन क्रिया वर्तते तस्याः भोजन क्रियायाः कर्ता भिन्नः, दिनद्वयानन्तरं या भोजन क्रिया वर्तते तस्याः क्रियायाः कर्ता भिन्नः इति कृत्वा कर्तृभेदस्तु भवति, मध्यत्वमपि उपपादयितुं शक्यते, किन्तु त्वा प्रत्ययस्य उपपत्तिः न भवेत्। अतः अत्र उपाधिकृत भेदः अपि वक्तुं न शक्यते, तस्मात् एक एव देवदत्तः अस्ति। अतः देवदत्त रूप कर्त्र्योर्मध्ये द्वयः पदार्थस्य अभावात् तद्वाचकात् द्वयः शब्दात् पंचमी न स्यात् सप्तमी न स्यात्। अतः भाष्यकारैः कारक इत्यस्य शक्तिः अयम् अर्थः कृतः। तर्हि इदानीं धर्मी एक एव, किन्तु धर्मः निरूपक भेदात् भिद्यते, कर्तृत्व धर्मः निरूपक भेदात् भिद्यते। एकस्मिन्नेव धर्मिणि अनेके धर्माः भवितुमर्हन्ति। इदानीं पुत्रत्वं पितृत्वं च भिन्न धर्मौ स्तः अस्ति न वा? यदि कस्यचित् पिता जीवति माता वा जीवति, तस्य विवाहः जातः वर्तते, पुत्रः पुत्री वा अस्ति, तर्हि यः पुरुषः वर्तते तस्मिन् पुत्रत्वम् अस्ति न वा, पितृत्वम् अस्ति न वा? तर्हि वर्तते, यतोहि पुत्रत्व निरूपकं भिन्नं वर्तते, एवञ्च पितृत्व निरूपकं भिन्नं वर्तते, अस्ति न वा? तर्हि एकस्मिन्नेव धर्मणि पुत्रत्वमपि भवति पितृत्वमपि भवति। तद्वत् एकस्मिन्नेव देवदत्ते धर्मणि निरूपक भेदात् भिन्नौ कर्तृत्व रूपौ धर्मौ भवितुम् अर्हतः। अतः इदानीं द्वौ कर्तृत्व धर्मौ जातौ, तर्हि द्वयोः कर्तृत्व रूप कारकयोः मध्ये यौ कालाध्वानौ तद्वाचकात् शब्दात् सप्तमी पंचम्यौ स्तः। तथा सति अत्र देवदत्तः अद्य भुक्त्वा द्वयह्नात् द्वयह्निवा भोक्ता इत्यत्र पंचमी अपि भवति सप्तमी अपि भवति। एवं खलु? देवदत्तः अद्य गत्वा द्वयह्नि द्वयह्नाद्वा क्रोशं गन्ता इत्यादि स्थलेपि सप्तमी पंचमी पंचमी भविष्यतः। अतः भाष्यकारैः सप्तमी पंचम्यौ कारक मध्ये इति सूत्र घटक कारक शब्दस्य शक्तिरेव अर्थः कृतः, न तु शक्तिमान अर्थः। तस्मात् शक्तिरेव कारकं वर्तते, सा शक्तिरेव सुबादि विभक्तीनाम् अर्थः। अतः कारिकायां शक्तिरेव वा इत्युक्तम्। कारक षष्ठ्यास्तु शक्तिरेव इति अलम्। सप्तमी पंचम्यौ कारक मध्ये इति सूत्रे शक्तिः कारकम् इति पक्षस्य भाष्ये दर्शनात्। एवं च देवदत्तस्य गौः इदानीं तथा सति वाक्यार्थबोधः शाब्दबोधः कः भवति? देवदत्तस्य गौः ब्राह्मणाय गेहाद् गंगायां हस्तेन मया दीयते। हस्तेन मया दीयते। हस्तेन मया दीयते कर्तृवाचकं
अर्थात कर्तुः कर्मणः करणस्य संप्रदानस्य अपादानस्य अधिकरणस्य च प्रयोगः वर्तते। तादृशस्थले कीदृशः शाब्दबोधः भवति इति शाब्दबोधं दर्शयन्ति। मदभिन्न आश्रय कर्तृकः गोकर्मकः हस्तकरणकः इदानीं गेहावधिकः गंगाधिकरणकः ब्राह्मणोद्देश्यकः दानानुकूलो व्यापारः अथवा त्यागानुकूलो व्यापारः इति वाक्यार्थबोधः भवति। इत्यत्र देवदत्त संबंधिनी या गौः तदभिन्नाश्रयक त्यागानुकूलो ब्राह्मणोद्देश्यकः गेहनिष्ठ विभागजनकः गंगाधिकरणकः हस्तकरणकः मन्निष्ठो व्यापारः इति बोधः। यथा यथम उक्त प्रकारेण। यथा यथम इत्युक्ते यथा यथम विभक्त्यर्था। यथा यथम इत्युक्ते उक्त प्रकारेण। द्वितीया विभक्तेः कर्मत्व शक्ति अर्थात् तृतीया विभक्तेः करणत्व शक्ति अर्थात् इति यथा यथम इत्युक्ते उक्त प्रकारेण यथा मया पूर्वं निरूपितं तेन प्रकारेण। अत्र मानम उपदर्शयन् घटं जानाति इत्यादौ द्वितीयायाः विषयतायां लक्षण इति बहुभाकुलं वदतः नैयायिकादीन् प्रति आह सुपां कर्मेति। सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङां प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा। इतः विषयः भिद्यते स्वः समाप्ति भविष्यति खलु। एवं किं तत्र प्रकृत्यर्थस्य कुत्र एकम् उदाहरणं वदतु तदा वदामि। देवतः ग्रामं गच्छति। अस्तु ग्रामं गच्छति। अत्र ग्रामशब्दस्य अर्थः ग्रामः, अं विभक्तेः अर्थः कर्मत्वं। तत्र वृत्तित्वसम्बन्धेन अथवा आधेयतासम्बन्धेन कर्मत्वे ग्रामपदार्थस्य अन्वयः। ग्रामवृत्ति यत् कर्मत्वं तस्य निरूपकत्वसम्बन्धेन फले अन्वयः। ग्रामवृत्ति कर्मत्व निरूपक संयोगानुकूलो व्यापारः ग्रामं गच्छति इत्यस्मात् वाक्यात् वाक्यार्थः। अवगतम्? अस्तु। शान्तिः। हरिः ओम सत्यार्पणमस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।